न केवलं व्याकरणे न्यायशास्त्रेऽपि तावत् व्याकरणपरिष्कारे एतेषां महती गतिः। एते आचार्याः स्वनामधन्याः प्रोफेसर् विष्णुकांत पांडेय महोदयाः अस्माकं केंद्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरस्य एते आचार्याः सन्ति। और एकं तथा विधम एकां सूचनामपि अहं दातुमिच्छामि। अयं यो हि कार्यक्रमः तस्य उपक्रमत्वेन एते एव आचार्याः प्रवर्तकाः आसन्। प्रथमं एतैः सह मया विचारः कृतः तादृशः कश्चन ग्रन्थः अस्माभिः स्वीकर्तव्यः यस्य पाठः स्यात्। एते एव आचार्याः एवम् उक्तवन्तः अस्मिन् ग्रन्थे अस्माकं कार्यक्रमः भवेत्। अतः अस्य कारणभूताः इमे एव आचार्याः सन्ति। अतएव ते विशेषरूपेण अभिवन्दनीयाः धन्यवादार्हाः सन्ति एते आचार्याः। एतेषां स्वागतं करोमि। अस्य वेबिनार कार्यक्रमस्य सर्वेषां प्रतिभागिनां छात्राणां च पक्षतः भवताम् आचार्याणां स्वागतं व्याहरामि। अतः कृष्णदेव शुक्लः यथासमयम् अस्माकं कार्यक्रमः प्रारभ्येत। झटिति एकेन मङ्गलाचरणेन कार्यक्रमम् अमुं समारम्भं करोतु येन कार्यक्रमः स्यात्। बर्हापीडं नटवरवपुः करुणयो करुणिकारं बिभ्रदवासः कनककपुषं वैजयन्तीं च मालां रन्ध्रानवेणोरधरसुधया पूरयन् गोपवृन्दैर्वृन्दारण्यं स्वपदरमणं प्राविशदगीतकीर्तिः वृन्दारण्यं स्वपदरमणं प्राविशदगीतकीर्तिः। साधु साधु। आचार्यान् प्रणम्य स्वागतं च विधाय साक्षात् निवेदयामि यत्ते अद्य प्रभृति यो अस्माकं पाठः तस्य अध्यापनेन अस्मान् अनुगृह्णन्तु आचार्याः। इदानीं यावत् भवन्तः सर्वेपि तावत् भूषणसारस्य धात्वर्थ प्रकरणस्य सप्तमकारिकापर्यन्तं यावन्तः सिद्धान्ताः न्याय वैशेषिकमते ते अपि भवन्तः श्रुतवन्तः। एवं च तान् सिद्धान्तान् उपक्रम्य अग्रिमा या शंका वर्तते यस्याः समाधानम् अष्टमकारिकायाम् आचार्यैः कौण्डभट्टैः कृतमस्ति। अतः तत्सर्वं पक्षमादाय एतेषाम् आचार्यवर्याणाम् अद्य व्याख्यानं भविष्यति। अष्टमकारिकायाः प्रसङ्गमादाय ततः सावधानेन अस्माभिः तत् श्रोतव्यम्। एवं च मध्ये यथा किमपि व्यवधानं न स्यात्। यदा प्रसङ्गं पूर्णतां यास्यति तदनन्तरमेव कश्चन प्रश्नः जिज्ञासा वा कर्तव्या अस्माभिः। अतः एकं प्रकरणम् अथवा एकः यो हि विषयः स यथा समाप्तिं यास्यति तदनन्तरं प्रश्नः मध्ये व्यवधानं न भवति यतोहि पाठक्रमे कश्चन किमपि व्यवधानं भवति। अतः इति ध्यात्वैव ध्यानेन सर्वे श्रोष्यन्ति। निवेद्यन्ते आचार्याः अस्माकं विष्णुकांत पांडे महोदयाः सादरम्। हाँ, सर्वेभ्यो नमो नमः। हाँ, ध्वनिः आगच्छति न? आगच्छति आगच्छति। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीलक्ष्मी रमणं नौमि गौरी रमणरूपिणं स्फोटरूपं यतः सर्वं जगदे तद्विवर्तते। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। सर्वेभ्यो नमो नमः। ये अत्र वरिष्ठाः वर्तन्ते तान् सर्वान् वरिष्ठान् विदुषः प्रणम्य विशेषतः अत्र दृश्यन्ते सर्वस्यापि कार्यक्रमस्य संयोजकाः आचार्य राजधर मिश्र महोदयाः। एते स्नेहेन
माम् एवं वदन्ति, यद्यपि एते एव महान्तः वैयाकरणाः वर्तन्ते, तथापि एतान् प्रणम्य अत्र अशोक तिवारी गुरुचरणाः वर्तन्ते न वा? अद्य न दृश्यन्ते इदानीम्। अच्छा, तान् सर्वम् उमेश नेपाल महोदयाः। सोऽपि आगमिष्यति इदानीमेव। अच्छा अच्छा, हाँ, सर्वान् अभिवन्द्य इदानीम् अग्रिमं पाठं पाठयितुम् उपक्रमे। तत्र आदौ यतोहि अग्रिमः यः श्लोकः वर्तते, अग्रिमस्य श्लोकस्य कारिकायाः वा अवतरणं किम् इति प्रतिपादनात् पूर्वं प्रस्तावनारूपेण किञ्चित् वक्तव्यमिति कृत्वा वदामि। अत्र इदानीं यावत् भवद्भिः सप्तकारिकां यावत् अधीतवन्तः, तत्र अन्ते द्वौ श्लोकौ वर्तेते, तत्तु अन्तर्गतत्वेन वर्तन्ते। वस्तुतः पञ्चमः यः श्लोकः वर्तते, व्यापारो भावनासैव उत्पादनासैव च क्रिया, क्रियो अकर्मकतापत्तिर्न हि यत्नो अर्थयिष्यते इति इत्यस्यैव व्याख्यानप्रसङ्गे अन्तर्भूतत्वेन द्वौ श्लोकौ समागतौ। तस्यापि अध्ययनं भवन्तः कृतवन्तः इति यथा आचार्यप्रवरैः उक्तम्। अत्र प्रस्तावनारूपेण एवं भवन्तः जानन्तु, यतो हि मीमांसकवैयाकरणयोः मध्ये विरोधः इदानीं प्रचलति। तत्र मीमांसकाः फलमात्रं धात्वर्थः, व्यापारस्तु प्रत्यार्थः आख्यातार्थः इति वदन्ति। वैयाकरणाः फलव्यापारौ धात्वर्थौ इति वैयाकरणानां मतम्। तत्र फलमात्रं धात्वर्थः व्यापारः प्रत्यार्थः इति मीमांसकैः अङ्गीक्रियते, स्वीक्रियते। तत्र यदि व्यापारस्य धात्वर्थत्वं न स्यात् तर्हि सकर्मका अकर्मक व्यवस्था या वर्तते सा व्यवस्था उच्छिन्ना स्यात्, तस्या व्यवस्थायाः उच्छेदः स्यात्। तथा च गम त्यज धातोः पर्यायतापत्तिः अपि स्यात्। इत्येतत् सर्वं भवद्भिः अधीतवन्तः इति मन्ये। अत्र इमं श्लोकं कौण्डभट्टः कथं लिखति, अस्मात् कारणात् लिखति, यतो हि वैयाकरणैः यः दोषः दत्तः, व्यापारो भावनासैव उत्पादनासैव च क्रिया इति प्रतिपाद्य यः दोषः दत्तः, सकर्मकाकर्मक व्यवस्थायाः उच्छेदापत्तिः स्यात् इति दोषः। तथा च आख्यातार्थ तथा च धात्वर्थ व्यापाराश्रयत्वं कर्तृत्वम् इति कर्तुः लक्षणं यत् प्रतिपादितं तदपि न संभवति। यतो हि धात्वर्थ भावना एव नास्ति, धात्वर्थ भावना नास्ति, आख्यातार्थ भावना वर्तते मीमांसकानां मते। अतः धात्वर्थ व्यापाराश्रयत्वं कर्तृत्वम् इति लक्षणमपि न संभवति। इदानीं मीमांसकः तं दोषं दूरीकर्तुं प्रभवति। अर्थात् मीमांसकेन येन प्रकारेण स दोषः दूरीक्रियते, सकर्मकाकर्मक व्यवस्थायाः उच्छेदापत्तिरूपः यः दोषः, तस्य दोषस्य निराकरणं मीमांसकैः अपि क्रियते। धात्वर्थ व्यापाराश्रयत्वं कर्तृत्वम् इति कर्तुः जल्लक्षणं तस्यापि समाधानं करोति, यत् अस्माकं मतेपि कर्तुः लक्षणं संभवति। भवतु नाम धात्वर्थ व्यापाराश्रयत्वम्, अस्माकं मते आख्यातार्थ भावना, आख्यातार्थ व्यापारः, तर्हि आख्यातार्थ व्यापाराश्रयत्वं कर्तृत्वम् इति कर्तृत्वलक्षणं संभवति अस्माकं मते। तथा च
अस्माकं मते सकर्मक सकर्मक धातोः लक्षणमपि सकर्मकत्वमपि सम्भवति अकर्मकत्वमपि सम्भवति इति एतत् यत् मीमांसकैः प्रतिपाद्यते तत् खण्डयितुमेव अवतरणरूपेण कौण्डभट्टः वदति। कौण्डभट्टः किं वदति? कौण्डभट्टः वदति एवं सिद्ध्यतु फलव्यापारयोर्वाचकत्वम्। फलव्यापारयोर्वाचकत्वम् एवं अर्थात यावत्यः युक्तयः दत्ताः सन्ति, यावन्ति प्रमाणानि दत्तानि सन्ति, तैः प्रमाणैः ताभिः युक्तिभिः किं साध्यते? ताभिः युक्तिभिः फलव्यापारयोर्वाचकत्वं साध्यते। फलव्यापारयोर्वाच्यत्वं साध्यते। धातोरेव फलव्यापारयोः धातुना एव फलरूपः अर्थः उपस्थितो भवति। धातुना एव व्यापाररूपः अर्थोऽपि उपस्थितो भवति इत्येवं नास्ति। फलव्यापारयोर्वाच्यत्वं स्यात्, अर्थेन उपस्थितिः स्यात्, किन्तु अर्थात् तिङन्तपदवाच्यत्वं स्यात् इति तात्पर्यमस्ति। अत्र वाच्यत्वं फलव्यापारयोर्वाच्यत्वम् अर्थात् तिङन्तपदवाच्यत्वं, यतोहि पचत् इत्यत्र आख्यातांशो वर्तते, धात्वांशो वर्तते। अतः आख्यातांशेन व्यापाररूपः अर्थः उपस्थितो भविष्यति, तथा च धात्वंशेन फलरूपः अर्थः उपस्थितो भविष्यति। अतः फलव्यापारयोर्वाच्यत्वं तिङन्तपदवाच्यत्वं भवेत्। यतोहि व्यापारो भावना सैव उत्पादना सैव च क्रिया इति श्लोके न कुत्रापि धातोः निवेशः कृतः। इति धातुना धातुवाच्यत्वमेव फलव्यापारयोः वर्तते इति न कुत्रापि उल्लेखः कृतः तस्मिन् श्लोके। व्यापारो भावना सैव उत्पादना सैव च क्रिया इति श्लोके। अस्मात् कारणात् फलव्यापारयोर्वाच्यत्वं तिङन्तपदवाच्यत्वं फलव्यापारयोः स्यात्, किन्तु सा या भावना वर्तते वाच्यत्वेन उपस्थिता या भावना, सा च भावना आख्यातवाच्यैव वर्तते इति मीमांसकः वदति। आख्यातवाच्य न तु धातोः। प्राधान्येन प्रतीयमानस्य व्यापारस्य धात्वर्थतायाः प्रकृतिप्रत्ययार्थयोः प्रत्यार्थस्य प्राधान्यमिति न्यायविरुद्धत्वात् न धातोः उच्यते। धातुना व्यापाररूपः अर्थोऽपि उपस्थितो भवति इत्येवं नास्ति। मीमांसकः वदति धातुना व्यापाररूपः अर्थः उपस्थितो भविष्यति इति एवं नास्ति। यतोहि नियमः वर्तते प्राधान्येन प्रतीयमानस्य व्यापारस्य धात्वार्थतायाः, अर्थात् यदि व्यापारः धात्वर्थः स्यात् तर्हि एकः नियमः वर्तते प्रकृति प्रत्ययार्थयोः प्रत्यार्थस्यैव प्राधान्यम्। प्रकृति प्रत्ययौ सार्थं भूतः तयोः प्रत्यार्थस्यैव प्राधान्यम्। अर्थात यः प्रधानं स प्रत्ययार्थः, यः प्रत्ययार्थः स प्रधानम्। अत्र प्राधान्यं भावनायाः व्यापारस्य प्राधान्यं वर्तते। अतः प्राधान्यानुरोधात् आख्यातवाच्यैव भावना वर्तते, व्यापारः वर्तते इति मीमांसकः वदति कि प्रकृतिप्रत्ययार्थयोः प्रत्यार्थस्य प्राधान्यम् इति नियमानुरोधेन भावनारूपः च अर्थः वर्तते। यतोहि भावनारूपः तिङन्तस्थले भावनारूपस्य अर्थस्य प्राधान्यं वर्तते। अस्मात् कारणात् प्राधान्यानुरोधात् आख्यातवाच्यैव भावना भवितव्या। प्रकृतिप्रत्यय ज प्रधानं स प्रत्ययार्थः इति नियमानुरोधात्। यदि धात्वर्थत्वं स्यात् तर्हि प्रकृतिप्रत्ययौ सार्थं भूतः तयोः प्रत्यार्थस्य प्राधान्यम् इति न्यायविरुद्धत्वं स्यात्। इति न्यायेन साकं न्यायेन सह विरोधः स्यात्। यतोहि ज प्रधानं स प्रत्यार्थः, ज प्रत्यार्थः स प्रधानम् इति नियमानुसरणेन प्राधान्यं यतोहि भावनायाः प्राधान्यं व्यापारस्य प्राधान्यम्
अतः भावनारूपः च अर्थः स भावनारूपः अर्थः कस्य भावनारूपः अर्थः आख्यातस्यैव वक्तव्यम् आख्यातवाच्यैव भावना अन्यथा प्रकृतिप्रत्ययोः प्रत्यार्थस्य उपादानविधि न्यायविरुद्धत्वं स्यात् तथा च तदागमे हि दृश्यते इति न्यायविरुद्धत्वाच्च अपरः हेतु दत्तः अत्र अरुचि वर्तते प्रकृतिप्रत्ययार्थयोः प्रत्यार्थस्यैव प्राधान्यम् इत्यत्र अरुचि का वर्तते अरुचि वर्तते जः प्रत्ययार्थः स सर्वत्र प्रधानमेव भवति इति नास्ति कथं यथा अजा इति उच्चार्यते सति अजा इत्यत्र अज प्रकृति वर्तते ताप प्रत्यय वर्तते ताप प्रत्ययेन उपस्थितः स्थित्वरूपः च अर्थः स च स्थित्वरूपः अर्थः विशेषणत्वेन प्रकृत्यर्थे स्थित्वरूपः अर्थः विशेषणत्वेन वर्तते अतः एवमेव न केवलम् अजा इत्यत्रैव अपि तु रामः रामौ रामाः रामं रामौ इत्यादि स्थलेपि यत्र संख्यायाः उपस्थितिः संख्यायाः अपि विशेषणत्वं प्रकृत्यर्थे संख्या विशेषणीभूता भवति अस्मात् कारणात् संख्यारूपः अर्थः प्रत्ययस्य संख्यारूपः अर्थः स्थित्वरूपः अर्थः प्रत्ययस्य अतः स्थित्वरूपार्थस्य प्रत्यार्थत्वेपि संख्यारूपार्थस्य प्रत्यार्थत्वेपि तस्य प्राधान्यं न दृश्यते अस्मात् कारणात् प्राधान्यं न दृश्यते अस्मात् कारणात् सर्वत्र प्रत्यार्थः प्रधानमेव भवति इति वक्तुं न शक्यते अतः न्यायविरुद्धत्वं नास्ति इति मनसि निधाय इति अरुचेः अपरम् उच्यते तदागमे हि दृश्यते इति न्यायविरुद्धत्वाच्च अयं भावः तदागमे इति दृश्यते अर्थात् जस्य आगमे यद् दृश्यते स तस्यैव अर्थः यथा पाचकः इति वर्तते पाचकः इत्यत्र पच धातोः अर्थः फलम् अथवा फलव्यापारौ वैयाकरणानां मते फलव्यापारौ मीमांसकानां मते फलमात्रं तथा च डबुल प्रत्ययस्य अर्थः कर्ता कर्तृरूपः अर्थः डबुल प्रत्ययस्य तर्हि डबुल प्रत्यय पच इति उच्चार्यते सति कर्तृरूपः अर्थः न दृश्यते अतः डबुल प्रत्ययागमे सति कर्तृरूपः अर्थः दृश्यते अतः जस्य आगमे अर्थात डबुल प्रत्ययस्य आगमे आगमनानन्तरं कर्तृरूपः अर्थः बोध्यते कर्तृरूपः अर्थः उपस्थितो भवति अतः कर्तृरूपः अर्थः डबुल प्रत्ययस्य इति अवगम्यते तदागमे इति दृश्यते इति न्यायस्य स्वरूपम् अथवा संख्या वर्तते एक वचनागमे सति संख्यारूपः अर्थः बोध्यते यतो हि द्वैकयोर्द्विवचनैकवचने बहुवचनम् इत्यादिना संख्यारूपे अर्थे बोध्यते तर्हि एकवचनागमे द्विवचनागमे बहुवचनागमे एकत्वरूपः अर्थः एकवचनागमे एकत्वरूपः अर्थः द्विवचनागमे द्वित्वरूपः अर्थः बहुवचनागमे बहुत्वरूपः अर्थः बोध्यते अस्मात् कारणात् ज्ञायते यत् एकवचनस्य द्विवचनस्य बहुवचनस्य एकत्वरूपः अर्थः द्वित्वरूपः अर्थः बहुत्वरूपः अर्थः भवति क्रमेण इति भवद्भिः सर्वैः अवगन्तव्यम् इत्थं किमायाति एकवचनागमे सति एकत्वरूपः अर्थः बोध्यते अतः एकत्वरूपः अर्थः एकत्वस्य तेन प्रकारेण डबुल प्रत्ययागमे सति कर्तृरूपः अर्थः बोध्यते कर्तृरूपः अर्थः डबुल प्रत्ययस्य तेनैव प्रकारेण एकवचनागमे एकत्वरूपः अर्थः बोध्यते एकत्वरूपः अर्थः एकवचनस्य इति तदागमे इति इत्यनेन बोध्यते तदागमे इति दृश्यते इति न्यायविरुद्धत्वाच्च अत्र किमस्ति अत्र एवमस्ति कि धातुना
यदा पचति उच्चार्यते तिङ् प्रत्ययस्य आख्यात रूपागमे सति व्यापार रूप अर्थ बुध्यते अस्मात् कारणात् आख्यातस्य व्यापार रूप अर्थ वर्तते इत्यनेन ज्ञायते यत् आख्यात अर्थ किमपि वक्तव्यं किम्? नहीं किमपि वक्तव्यं कश्चन आगतः एवं छात्रः तर्हि आख्यात रूप आख्यातस्यैव व्यापार रूप आख्याते पठितस्थले किमस्ति मीमांसकः वदति आख्यातागमे सति व्यापार रूप अर्थ बुध्यते अस्मात् कारणात् व्यापार रूप अर्थ आख्यातस्य वर्तते इति तदागमे दृश्यते इति न्यायविरुद्धत्वात् च। एवं पुनः मीमांसकः वदति यत् सकर्मका मीमांसकं प्रति दोषः दत्तः वैयाकरणैः यत् सकर्मका कर्मक व्यवस्था या उच्छेदापत्ति स्यात् अर्थात स्वार्थ फल व्यधिकरण व्यापार वाचकत्वं सकर्मकत्वं स्वार्थ फल समानाधिकरण व्यापार वाचकत्वं अकर्मकत्वं यदा फल व्यापारौ धात्वर्थौ स्याताम् तदानीमेव स्वार्थ फल व्यधिकरण व्यापार वाचकत्वं धातौ गमिष्यति स्वार्थ समानाधिकरण फलवाचकत्वं व्यापार धातौ गमिष्यति तदानीमेव धातु सकर्मकः अकर्मको वा भविष्यति। इदानीं धात्वर्थः यदि व्यापार रूप अर्थ न स्यात् व्यापार रूप अर्थ धात्वर्थ न स्यात् तर्हि सकर्मकः कर्मक व्यवस्थोच्छेदापत्तिः स्यात् इति वैयाकरणैः दत्तः आसीत्। इदानीं तं दोषमपि निराकरोति मीमांसकः वदति अस्माकं मते मीमांसकः वदति अस्माकं मते स्वार्थ फल व्यधिकरण व्यापार वाचकत्वं स्वार्थ फल समानाधिकरण व्यापार वाचकत्वं वा सकर्मकत्वम् अकर्मकत्वम् इति अस्माभिः नाङ्गीक्रियते। इदं लक्षणं सकर्मकस्य न स्वीक्रियते अपितु सकर्मकस्य अकर्मकस्य किं लक्षणं तदानीं मीमांसकः वदति मीमांसकः स्वयुक्त आख्यातार्थ व्यापार व्यधिकरण फलवाचकत्वं सकर्मकत्वं स्वपदेन प्रकृत धातु रूपं गृह्यते। स्वयुक्त इति आख्यातार्थ व्यापारे विशेषणं प्रकृत स्वयुक्त इति आख्याते विशेषणं स्वयुक्त आख्यातार्थ इति व्यापारे विशेषणं स्वपदेन प्रकृत धातुः स्वयुक्त यथा पचति इत्यत्र पचति पच धातु सकर्मकः अस्ति वैयाकरणानां मते पच धातुः सकर्मकः कथमस्ति वैयाकरणः वदति स्वार्थ धात्वर्थ फलमपि अस्ति धात्वर्थ व्यापारः अपि अस्ति अर्थात् धात्वर्थ फलस्य आश्रयः तण्डुलः वर्तते धात्वर्थ फलमस्ति विक्लितिः तदनुकूलः व्यापारः फुत्कारादिरूपः व्यापारः तर्हि धात्वर्थ फलं विक्लिति रूपं फलं यद् वर्तते तस्य आश्रयः तण्डुलः भवति तथा च व्यापारः च वर्तते तस्य आश्रयः कर्ता भवति देवदत्तः तण्डुलं पचति इत्यादौ तर्हि पच धातुः तर्हि फलव्यापारयोर्वैयधिकरणम् अस्ति वैयधिकरणम् अर्थात् फलाश्रयः पृथक् अस्ति व्यापाराश्रयः पृथक् अस्ति फलाश्रयः कर्म व्यापाराश्रयः कर्ता इति कृत्वा वैयधिकरणं यदि स्वार्थ धात्वर्थ फलव्यापारयोर्वैयधिकरण्यम् अस्ति अस्मात् कारणात् धातु पच धातु सकर्मकः एवमेव अकर्मक स्थले यत्र अकर्मकः धातुः तत्र एकत्रैव कर्तर्येव फलमपि तिष्ठति व्यापारोऽपि तिष्ठति धातु अकर्मकः सेन क्रिया अपि देवदत्ते तिष्ठति व्यापारः अपि देवदत्ते इति कृत्वा सिंह धातु अकर्मकः वर्तते फलव्यापार्थ धात्वर्थ फलव्यापारयोः तत्र स्वादि समानाधिकरणम् अस्ति सिंह धातु अतः धातुः अकर्मकः सिंह धातु अकर्मकः वर्तते। अत्र मीमांसकानां वैयाकरणानां मते सकर्मक अकर्मक व्यवस्थाया उच्छेदापत्तिः यतोहि धात्वर्थ व्यापारः फलं स्यात् तदानीमेव सकर्मकत्वम् अकर्मकत्वं स्यात्। इदानीं तं दोषं निराकरोति मीमांसकः वदति पचति इत्यत्र युक्त अर्थात् योगत्वं कथं स्वाप्यहुत्वसंबंधेन अर्थात धातोः स्वाप्यहुत्व
व्यवहितोत्तरत्व संबंधेन आख्याते अन्वयः तर्हि पचति इत्यत्र स्वपदेन पच धातुः स्वयुक्त आख्यातं किमस्ति पच धातुना युक्तम् आख्यातम् अस्ति पचति इत्यत्र तिङ् इति आख्यातं स्वयुक्त आख्यातं तिङ् स्वयुक्त आख्यातार्थ यतो हि मीमांसकः वदति आख्यातार्थ भावना आख्यातार्थ व्यापार स्वयुक्त आख्यातार्थ व्यापार स्वयुक्त आख्यातार्थ व्यापार वैयधिकरण्यम स्वयुक्त आख्यातार्थ व्यापार कुत्र तिष्ठति स्वयुक्त आख्याता देवदत्त तण्डुलं पचति तत्र स्वयुक्त आख्यातार्थ व्यापार देवदत्ते तिष्ठति फुत्कारादि रूप व्यापार देव अधि शरणादारभ्य अध शरणान्तं जः व्यापार रूप वर्तते स च व्यापार कुत्र तिष्ठति देवदत्ते तिष्ठति स्वयुक्त आख्यातार्थ व्यापाराश्रय देवदत्त वैयधिकरणम् अस्ति अर्थात आख्यातार्थ वैयधिकरण फलवाचकत्वं फलं कुत्र तिष्ठति फलाश्रय तण्डुलः वर्तते अर्थात स्वयुक्त आख्यातार्थ व्यापार वैयधिकरण फलवाचकत्वं पच धातुः वर्तते इति कृत्वा पच धातुः सकर्मकः वर्तते एवमेव अकर्मक स्थलेपि अन्वय अंगीकर्तव्य अयं भावः मीमांसकैः किं कृतं वैयाकरणैः कृतम् आसीत् यत् स्वार्थ धात्वर्थ एव फलं व्यापारः सकर्मक कर्मक लक्षणे स्वार्थ धातोः एव धात्वर्थ सन्निवेशः कृतः आसीत् अत्र मीमांसकैः किं कृतं स्वयुक्त आख्यातार्थ व्यापार इत्यस्य निवेशः कृतः तेन किं जातम् आख्यातार्थ व्यापार इति तेन उक्तम् अस्मात् कारणात् दोषस्य निराकरणं जातं तदेव उच्यते कि स्वयुक्त आख्यातार्थ व्यापार व्यधिकरण फलवाचकत्वं सकर्मकत्वम् एवमेव स्वयुक्त आख्यातार्थ व्यापार समानाधिकरण फलवाचकत्वम् अकर्मकत्वं सकर्मकत्वम् अकर्मकत्वं जद अस्ति तस्य संगति भविष्यति सकर्मका कर्मक व्यवस्थायाः उच्छेदः न भविष्यति इदानीं मीमांसकः वदति तदानीं वैयाकरणः वदति यत् यदा धात्वर्थ व्यापारः आसीत् तदानीं कर्तुः लक्षणम् आसीत् धात्वर्थ व्यापाराश्रयत्वम् इदानीं धात्वर्थ व्यापारः एव नास्ति तर्हि धात्वर्थ व्यापाराश्रयत्वं कथं तदानीं मीमांसकः वदति यत् अस्माकं मते धात्वर्थ व्यापाराश्रयत्वं कर्तृत्वम् इति लक्षणं नास्ति अस्माकं मते आख्यातार्थ व्यापाराश्रयत्वं कर्तृत्वम् इति कर्तुः लक्षणं भविष्यति आख्यातार्थ व्यापाराश्रयत्वं कर्तृत्वम् इति कर्तृत्व लक्षणमपि निष्पद्यते अतः दोषः अस्माकं मतेपि नास्ति इति मीमांसकः वदति तादृशं मीमांसकं मन्यं प्रति वैयाकरणः वदति यदि एवं भवद्भिः एतत् मतं निराकर्तुम् एव अग्रिमः श्लोकः कौण्डभट्टः लिखति यदि मीमांसकः एवमपि ब्रूते यदि मीमांसकाः एवमपि वदन्ति तदानीमपि भवतां मतं दोषग्रस्तमेव यतो हि अस्माकं पार्श्वे इदानीमपि बहव्यः युक्तयः वर्तन्ते बहूनि प्रमाणानि सन्ति जैः प्रमाणैः चाभिः युक्तिभिः व्यापारस्य धात्वर्थत्वं साधयितुम् अस्माभिः शक्यते इति एतत् सर्वं मनसि निधाय तादृशं मीमांसकं मन्यं प्रति मीमांसकमन्यम् इत्यनेनापि बोध्यते किञ्चित् सूच्यते यत् आत्मानं मीमांसकं मन्यते इति मीमांसकमन्यः वस्तुतः ते वास्तविका मीमांसकाः न सन्ति इति तात्पर्यम् अस्ति कौण्डभट्टस्य वास्तविकाः ये मीमांसकाः वर्तन्ते तेषां मते फलव्यापारयोः धात्वर्थत्वमेव वर्तते इत्यपि सूचयति कौण्डभट्टः मीमांसकं मन्यम् इति पदेन अतः तादृशं मीमांसकं मन्यं प्रति तस्मात् करोतिर्धातोः स्यात् व्याख्यानं न त्वसौतिङां पक्वान् कृतवान् पाकं किङ्कृतं पक्वमित्यपि तस्मात् अर्थात अस्माकं कौण्डभट्टस्य बुद्धौ अस्माकं वैयाकरणानां बुद्धौ चतुर्दीक्षितः लिखति अतः अस्माकं वैयाकरणानां बुद्धौ
यावन्तः हेतवः सन्ति, यावन्ति प्रमाणानि सन्ति, तैः सर्वैः प्रमाणैः ताभिः सर्वाभिः युक्तिभिः तस्मात् युक्ते माने युक्तिभ्यः प्रमाणेभ्यः तस्मात् इत्यस्य युक्तिभ्यः माने बुद्धौ यतो हि तत्पदं किं भवति बुद्धिस्थे शक्ति तत्पदस्य वर्तते, तत्पदस्य बुद्धिस्थे शक्ति वर्तते, अतः बुद्धौ यावन्ति प्रमाणानि सन्ति यावत्यः युक्तयः वर्तन्ते ताभ्यः युक्तिभ्यः तथा च तेभ्यः प्रमाणेभ्यः किमस्ति कि करोतिर्धातोः स्यात् व्याख्यानं न तसौतिङाम् अयं भावः। तस्मादित्युक्ते वक्ष्यमाण हेतोः। हाँ, वक्ष्यमाण हेतु तस्मात् अभिप्रायस्तेतु माने बुद्धौ आम् इदानीम् अस्माकं बुद्धौ वक्ष्यमाण आम् आम् झा महोदय सम्यक् गणेश झा महोदय समागतः, तेषां स्वागतम्। प्रणामः वितरणेभ्यः प्रणामः। बुद्धौ यतो हि तथा मुनित्रयं नमस्कृत्य इत्यत्र इयम् इति निर्देशः वर्तते न, इयं वैयाकरण सिद्धान्त कौमुदी तत्र माने वक्ष्यमाण युक्तिभिः माने वक्ष्यमाण जा वर्तते तर्हि बुद्धिस्थः यः हेतुः स एव अग्रे वक्ष्यते इत्यर्थः। अग्रे वक्ष्यते बुद्धिस्थः आम् तदेव हेतुः बुद्धिस्थः यावन्तः हेतवः यावन्ति प्रमाणानि अग्रे वक्ष्यमाणानि प्रमाणानि सन्ति, अग्रे वक्ष्यमाणा हेतवः वर्तन्ते तैः सर्वैः तस्मात् अर्थात् तेभ्यः प्रमाणेभ्यः ताभ्यः युक्तिभ्यः इति तात्पर्यमस्ति। आम् तस्मात् करोतिर्धातोः स्यात् तर्हि मीमांसकैः किम् उक्तमासीत्, मीमांसकेन व्यापाररूपः अर्थः भावनारूपः अर्थः तिङः वर्तते, तत्र विवरणं प्रस्तुतमासीत्। मीमांसकैः उक्तमासीत् यत् पचति इत्यस्य विवरणमस्ति पाकं करोति, तत् पाकं करोति इत्यत्र करोति विवरणं यदस्ति तत् आख्यातस्य विवरणमस्ति, तथा च पाकम् इति यत् विवरणमस्ति तत् धातोः विवरणमस्ति। अतः करोति रूप विवरणं दृष्ट्वा अनुमीयते यत् व्यापाररूपः च अर्थः वर्तते स व्यापाररूपः अर्थः आख्यातस्य इति मीमांसकैः उक्तमासीत् पूर्वम्। अतः कं प्रतिवदति कि करोति इति यत् विवरणमस्ति तत् विवरणं धातोरेव वर्तते, तस्मात् करोतिर्धातोः स्यात् व्याख्यानं न तसौ तिङाम्। भवन्तः मीमांसकाः यत् वदन्ति यत् तिङः व्याख्यानमस्ति, तिङः विवरणमस्ति, करोति इति विवरणं तिङः वर्तते, तादृशं नास्ति व्याख्यानं न तसौ तिङाम्। तिङां करोति इति व्याख्यानं नास्ति, करोति इति विवरणं तिङां नास्ति इति भावः। पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि। पक्ववान् अर्थात् पक्ववान् इत्यत्र विवरणमस्ति पाकं कृतवान्, पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि। पक्ववान् कृतवान् पक्ववान् इत्यस्य विवरणं किमस्ति पाकं कृतवान्। तदानीं वैयाकरणः वदति यत् सामान्येन अर्थः मया अत्र प्रतिपाद्यते, विशेषतः अग्रे वक्ष्यते यतो हि पक्ववान् कृतवान् पाकं, पक्ववान् इत्यस्य विवरणमस्ति पाकं कृतवान्। पाकं कृतवान् इत्यत्र यदि भवद्भिः उच्यते आख्यातार्थः भावना तथा च करोति रूपं यत् विवरणमस्ति तद् विवरणम् आख्यातस्य विवरणं वर्तते, आख्यातस्य व्याख्यानमस्ति विवरणं व्याख्यानं। यदि अर्थात् आख्यातस्य व्याख्यानमस्ति करोति इति व्याख्यानं, तर्हि पचति इत्यत्र भवेत् नाम भवितुम् अर्हति, यदि भवितुम् अर्हति तर्हि भवेत्, किन्तु तथापि भवितुं न शक्यते इति वैयाकरणैः उक्तमासीत्। यत् पाकानुकूल व्यापारवान् कर्ता इत्यपि विवरणं भवितुम् अर्हति, भवतां विवरणं व्यापारप्रधानकं विवरणम् अस्माकं कर्तृप्रधानकमपि विवरणं भवितुं शक्यते इति पूर्वम् उक्तमासीत्। किन्तु भवतां यदि युक्ति स्वीकृता कदाचित् स्यात् तदापि
पक्वान् इत्यत्र तिङन्त पदं नास्ति। पक्वान् इति कृदन्तं पदमस्ति, तिङन्तं पदं नास्ति। तिङ आख्यात पदम् अत्र नास्ति। यदि आख्यातार्थ भावना वर्तते तर्हि पाकं कृतवान् इति तत् विवरणमस्ति। तर्हि अत्र करोति इति विवरणं कृतमस्ति, कृतवान् इति विवरणं कृतमस्ति, तर्हि धातुना विवरणं कृतमस्ति। तर्हि धातुना विवरणं भवति कथं कृतं? यदि आख्यातस्य व्यापार रूप अर्थ भावना रूप अर्थ यदि आख्यातस्य वर्तते तर्हि भगवान् इत्यत्र आख्यात पदं नास्ति। आख्याताभावे कथम अत्र भवद्भिः करोति इति धातुमादाय भवद्भिः विवरणं कृतम् इति तात्पर्यमस्ति। पक्वान् कृतवान् पाकं किं कृतं पक्वम् इत्यपि एवमेव पक्वम् इत्यस्यापि विवरणमस्ति। पक्वम् इत्यपि कृदन्तं पदमस्ति, पक्वान् इत्यपि कृदन्तं पदमस्ति। अत्र कृदन्तं पदं वर्तते और कृदन्तस्य पदस्य धातुना विवरणं प्रदर्शितं। मीमांसकैः अपि अङ्गीक्रियते पक्वान् इत्यस्य पाकं कृतवान्, पक्वम् इत्यस्य पाकं कृतम्। अर्थात एतेन ज्ञायते यत् पाकं करोति इति विवरणमाध्यमेन आख्यातार्थः कर्ता इति भवता स्वीक्रियते चेत् तर्हि पक्वान् इत्यत्रापि तादृशमेव विवरणं भवति। अत्र तु तिङन्तस्थलं नास्ति, तर्हि कर्ता कथं स्यात् इत्येव मन्ये। पक्वान् इत्यत्र धातुना विवरणं कृतमस्ति। धातुना विवरणं कथं भवद्भिः कृतं? धातु व्यापारार्थकः। तर्हि पक्वान् इत्यत्र धातोः अत्र अंशद्वयं। पक्वान् इत्यत्र पच इति एकः अंशः प्रकृत्यंशः, तथा च अक्तौतु इति प्रत्ययांशः। प्रत्ययांशेनापि भवद्भिः भावनानुच्यते, प्रकृत्यंशेनापि भवद्भिः भावनानुच्यते। तर्हि भावनारूपः अर्थः भावनार्थकम् अत्र विवरणं भवद्भिः कथं कृतम्? अग्रे अस्य मूलं यत् तात्पर्यम् अस्ति यत् अत्र पक्वान् इत्यत्र अक्तवतु प्रत्ययः भवितुं न शक्यते इति अग्रे प्रतिपादिष्यते। तदानीं यत् प्रतिपादनावसरे व्याख्यानं करिष्यामि। इदं तात्पर्यमस्ति यत् प्रकृत्यंशेनापि भावनानुच्यते, प्रत्यांशेनापि भावनानुच्यते। भावना क्रीधातुः व्यापारार्थकः भावनार्थकः। तर्हि क्रीधातुना विवरणं कथं भवद्भिः कृतम् इति तात्पर्यं मन्ये। किं कृतं पक्वम् इत्यत्रापि तादृश एव अभिप्रायः वर्तते। अतः इदानीं सामान्येन अर्थम् उक्त्वा श्लोकस्य अग्रे कौण्डभट्टस्य यद् हार्दभावः तं प्रतिपादयामि। यत् व्याख्यानमस्ति तत् प्रतिपाद्यते मया। तस्मात् इत्यस्य अभिप्रायस्थ हेतु यथा गणेश्वर झा महोदयेन उक्तम् अभिप्रायस्थ अर्थात् बुद्धौ प्रदास्यमाणाः यावन्तः हेतवः वर्तन्ते ते सर्वेपि हेतवः अत्र विवक्षिताः वर्तन्ते। तानि सर्वाणि प्रमाणानि अत्र विवक्षितानि वर्तन्ते। भक्षमाणानि प्रमाणानि भक्षमाणेभ्यः प्रमाणेभ्यः भक्षमाणाभ्यः युक्तिभ्यः इति तात्पर्यमस्ति। तस्मात् इत्यस्य स च इत्थम् इदानीं हेतु दीयते। स च हेतुः इत्थमस्ति अनेन प्रकारेण इति इत्थं फलमात्रस्य धात्वर्थत्वे ग्रामो गमनवान् इति प्रयोगापत्तिः संयोगाश्रयत्वात्। एवमस्ति यत् मीमांसकैः भवद्भिः तत्र भवद्भिः मीमांसकैः यदि फलमात्रस्य धात्वर्थत्वम् क्रियते अंगीकृतः स्यात् तर्हि ग्रामो गमनवान् इति प्रयोगस्य आपत्तिः स्यात् संयोगाश्रयत्वात्। यतोहि संयोगरूपफलस्य आश्रयः ग्रामः वर्तते। इदं तात्पर्यमस्ति। अयं भावः वर्तते यत् यथा देवदत्तः गमनवान् इति प्रयोगः भवति। देवदत्तः गमनवान् इति प्रयोगः कथं भवति? यतोहि देवदत्ते गमधात्वर्थः वर्तते। गमधात्वर्थाश्रयत्वात् गमधात्वर्थाश्रयत्वं देवदत्ते वर्तते। अतः देवदत्तः गमनवान् इति प्रयोगो भवति। किन्तु यदि ग्रामो गमनवान्
तर्हि गम धातुना गमन इत्यनेन किमुच्यते? गमन इत्यनेन भवद्भिः तत्र धातुना संयोग रूप फलं मात्रम् उच्यते। यदि संयोग रूप फलं मात्रम् यदि उच्यते अत्र अयं भावः अयमस्ति यत् गमन इत्यनेन धात्वर्थः उच्यते। गमन इति प्रकृति प्रत्ययाभ्यां समूहेन लुट् प्रत्यांतेन गमन इत्यनेन किमस्ति? संयोग रूपः फलम् उच्यते। तर्हि गमन इत्यनेन संयोग रूपं फलम् उच्यते। तर्हि संयोग रूप फलाश्रयः फलाश्रयः कः? संयोग रूप फलाश्रयः ग्रामः वर्तते। संयोग रूप फलाश्रयः ग्रामः वर्तते। संयोग रूप फलम् अस्ति यस्य अस्मिन् वा संयोग रूप फलम् अत्र गमनवान् इत्यत्र मतु प्रत्ययः वर्तते। अर्थात् संयोग रूप फलम् अस्ति गमनम् अस्ति अस्मिन् इति गमनवान्। गमनं कुत्र अस्ति? गमनं ग्रामे वर्तते। गमन इत्यनेन फल संयोग रूप अर्थ विवक्षितः वर्तते। अतः संयोग रूपं फलं ग्रामे वर्तते। अतः जत्येन प्रकारेण देवदत्ते गमन रूप व्यापार वर्त यदि व्यापार रूप अर्थ स्वीक्रियते तर्हि देवदत्त गमनवान् इति प्रयोगः यथा भवति तत्र भवद्भिः मीमांसकैः व्यापार रूप अर्थ न स्वीक्रियते फल रूप अर्थ स्वीक्रियते। अस्मात् कारणात् ग्रामः गमनवान् इति प्रयोगापत्तिः स्यात्। संयोग अत्र गमन इत्यनेन संयोग रूप फलं विवक्षितं वर्तते। अस्मात् कारणात् उच्यते संयोगाश्रयत्वात्। फलानुत्पाददशायां व्यापारसत्त्वे पाको भवति इत्यनापत्तिः। व्यापार विगमे फलसत्त्वे पाको विद्यते इत्यनापत्तिश्च। अयं भावः पचति इति प्रयोगः कदा भवति? पचति इति प्रयोगः यदा पच धातुना व्यापार रूपः अर्थ उपस्थितो भवति। पच धातुना व्यापार रूपः अर्थ उपस्थितो भवति। व्यापारः तर्हि पाको भवति। तर्हि पचति इति प्रयोगो भवति। पाको भवति तर्हि पाक इत्यनेन फल रूपः अर्थः बुध्यते। तर्हि पाको भवति इत्यत्र पाकपदेन फलमुच्यते। तर्हि इदानीं व्यापारः प्रचलति। व्यापारेण किं भवति? व्यापारेण फलम् उत्पाद्यते। यदा व्यापारः भवति फलम् उद्दिश्य व्यापारः वृद्ध्यते। कञ्चित् फलं बुद्धौ आधारीकृत्य एव व्यापारः वृद्ध्यते। तर्हि व्यापारः कदा भवति? फलम् उद्दिश्य व्यापारो विधीयते। तर्हि फलं कदा भवति? फलं पश्चात् जन्यं भवति। यदा व्यापारः सम्पूर्णः व्यापारः भवति तदानीं फलम् उत्पद्यते। तर्हि फलम् इदानीं तु फलस्य उत्पत्तिः न जाता। पाक इत्यनेन फलमात्रम् उच्यते। तर्हि पाको भवति इत्यनेन अर्थात् पाको भवति इति प्रयोगः पाको यदा व्यापारः भवति तदानीं पाको भवति इति प्रयोगः इष्टः वर्तते। कदा अयं प्रयोगः इष्टः इति पूर्वं ज्ञातव्यं। पाको भवति इति प्रयोगः यदा व्यापारः भवति तदानीं पाको भवति इति प्रयोगः इष्टः वर्तते। व्यापारः प्रचलति चेत्, किन्तु यदा व्यापारः प्रचलति तदा पाको भवति इति प्रयोगः। किन्तु फलरूपः अर्थः यदि पाकपदेन बोध्यते तत्र भवद्भिः मीमांसकैः तर्हि पाकपदेन फलरूपः अर्थः तर्हि पाकम् अर्थात् फलं। तर्हि फलं तु इदानीं न भवति, इदानीं तु व्यापारः भवति। तर्हि पाको भवति इति प्रयोगः कथं स्यात्? पाकः भविष्यति इति प्रयोगः भवितव्यः। इत्यस्य आपत्तिः अपि अनेन सूचिता। पाकः भवति इत्यनेन पाको भविष्यति इति प्रयोगस्यापि आपत्तिः। तदेव उच्यते पाको भवति इत्यनापत्तिः। व्यापार विगमे फल सत्त्वे पाको विद्यते। यदि व्यापारः संजातः, व्यापारो जातः, यतो हि कालस्य व्यापारे अन्वयो भवति। व्यापारो जातः तर्हि कः लकारः इष्टः अस्ति? भूतलकारः।
भूतकालिकः व्यापारः जातः तर्हि भूतकालिक प्रयोगः इष्टः वर्तते किन्तु फलम् इदानीमपि व्यापारो जातः और फलम् इदानीं निष्पन्नम् अस्ति तर्हि फलं निष्पन्नं तर्हि पाकपदेन यदि फलम् उच्यते तर्हि पाको विद्यते फलं विद्यते इत्यर्थकः पाको विद्यते इत्यस्य आपत्तिः अपि स्यात् तर्हि पाको विद्यते इत्यस्य आपत्तिः स्यात् पाको विद्यते इत्यनेन पाको अभूत् इत्यस्य अनापत्तिः अपि सूचिता पाको अभूत् इति प्रयोगः इष्टः अस्ति व्यापारोचिता संजातः व्यापारोचिता अभूत् तदानीं पाको अभूत् इति प्रयोगः इष्टः अस्ति अत्र अस्मिन् स्तरे तर्हि पाको अभूत् इत्यस्य अनापत्तिः अपि सूचिता तदेव उच्यते फलमात्रस्य धात्वर्थत्वे यदा फलम् उत्पन्नं नास्ति अनुत्पादः अनुत्पत्तिः फलस्य अनुत्पत्तिदशायां पाको भवति इत्यस्य अनापत्तिः व्यापार विगमे व्यापारः जातः तदानीं फलम् इदानीमपि वर्तते तत्र भूतकालिकः प्रयोगः इष्टः वर्तते किन्तु भूतकालिकप्रयोगस्य अनापत्तिः स्यात् तथा च वर्तमानकाल ततो हि फलम् इदानीं वर्तते अतः वर्तमानकालस्य प्रयोगापत्तिः स्यात् इति सूचितम् यत्तु इदानीम् अत्र यो हि दोषः दत्तः वैयाकरणैः तं दोषं निराकर्तुं कश्चन केनचित् मीमांसकेन युक्ति दत्ता तां युक्तिं निराकर्तुं यत्वित्तनेन तां युक्तिं निराकर्तुमेव जत्तु इति उच्यते जत्तु इत्यादिना तां युक्तिमेव निराकरोति कौण्डभट्टः यत् अत्र यः दोषः दत्तः स दोषः यदि अनेन प्रकारेण यदि भवद्भिः वार्यते तथापि वारयितुं न शक्यते इति तात्पर्यमस्ति तात्पर्यं बुद्धौ मनसि निधाय कौण्डभट्टः यत्तु इति वदति यत्तु इति भावप्रत्ययस्य घयादे अनुकूलव्यापारवाचकत्वात् नानुपत्तिः अयं भावः मीमांसकः पुनः उत्थाय वदति यत् इदानीम् अहं पराहतो नास्मि इदानीमपि अस्माकं पार्श्वे युक्तिः वर्तते इदानीं मीमांसकः वदति का सा युक्तिः इदानीं मीमांसकः वदति अन्विताविधानवादिभिः किं क्रियते अन्विताविधानवादिनां नये अन्विते पदस्य शक्तिः वर्तते अन्विते पदस्य शक्तिः तर्हि अत्र किं भवति गमनवान् इत्यत्र द्वौ भागौ वर्तेते एकः प्रकृतिभागः गमन इत्यत्र गम इत्यनेन प्रकृतिभागः उच्यते लुट् प्रत्यय गम प्रकृतिभागः और लुट् प्रत्ययभागः तर्हि प्रत्ययभागस्य घयादेः अर्थात् आदिपदेन लुट् प्रत्ययस्य ग्रहणं गमनवान् इत्यत्र तर्हि अत्र गमनवान् इत्यत्र लुट् प्रत्ययः जो वर्तते तस्य लुट् प्रत्ययस्य अनुकूलव्यापारवाचकत्वम् अस्ति एवमेव पाको भवति इत्यत्र अपि अंशद्वयं वर्तते पच प्रकृत्यंशः और घय प्रत्ययांशः तर्हि पच इत्यनेन फलं मात्रम् उच्यते मीमांसके उच्यते फलमात्रम् उच्यते तथा च घय प्रत्ययेन अनुकूल व्यापारत्वम् उच्यते तर्हि अनुकूल व्यापारत्वमपि तर्हि अत्र पाक इत्यत्रापि किं समागतं पाक इत्यत्रापि फलमपि समागतं व्यापारोपि समागतः प्रत्यांशेन अनुकूल व्यापाररूपः अर्थः समागतः तर्हि अत्रापि पाक इत्यनेन फलमपि उच्यते व्यापारोपि उच्यते गमन इत्यनेन फलमपि उच्यते व्यापारोपि उच्यते तेन प्रकारेण भवद्भिः वैयाकरणैः धातुना किं क्रियते धातुना फलं व्यापारश्च उपस्थाप्यते तथा च व्यापाररूपः अर्थोपि वर्तते गमन इत्यत्र अतः ग्रामो गमनवान् इति प्रयोगो न भवति तथा च पाको विद्यते इत्यत्र व्यापाररूपः अर्थोपि वर्तते अस्मात् कारणात् पाको विद्यते इति अनापत्तिः अपि नास्ति पाको भवति इति अनापत्तिरपि नास्ति
इति येन प्रकारेण भवद्भिः वैयाकरणैः समाधानं दीयते तद्वत् अस्माभिः अपि क्रियते, अस्माभिः मीमांसकैः अपि क्रियते, यत् अन्विताभिधानवादिभिः मीमांसकैः अस्माभिः अपि क्रियते। तन्न इत्यनेन खण्ड्यते। वैयाकरणः इदानीं वदति तन्न ध्वनि ध्वनौ कस्य ध्वनौ किमपि व्यवधानम् आगतम् अस्ति। सा च युक्तिः कथमित्युक्ते आम् नहीं आसाद इदानीं मध्ये व्यवधानम् आसीत् आमाम्। ध्वनौ कदाचित् इदानीम् आगच्छति। आगच्छति हाँ आगच्छति। एतस्मिन् अस्मिन् उपक्रमे एव अहं सूचयामि एकेन छात्रेण तावत् शङ्का कृता अस्ति ग्रामः गतवान् अथवा गमनवान् तर्हि ग्रामो गमनवान् इत्येव प्रयोगः अस्ति, चिन्ता मास्तु। ग्रामो गमनवान् ग्रामो गमनवान् अयं छात्रः गमनवान् इति प्रथमवारम् एव अनेन छात्रेण श्रुतम्, एतावता शङ्का जाता। अतः गतवान् इति बहुभिः श्रुतम् आसीत्, तदेव चिन्ता शङ्का आसीत् तस्याः मन्ये। गमनवान् कदाचित् भवितुमर्हति, गमनवान् इत्यस्य स्थाने गतवान् इति यदि अनवधानात् उच्चारितं तर्हि गमनवान् नहीं भवता नोच्चारितं, भवता नोच्चारितं, गमनवान् छात्रस्य बुद्धौ यो हि संस्कारः प्रथमतः अस्ति गतवान् गतवान् इति बहुवारं श्रुतं तैः, अतएव गमनवान् इति नवीनं शब्दं विश्रुत्य शङ्का जाता यत्र अत्र गतवान् आसीत् गमनवान् वा। धन्यवादः, भवद्भिः शङ्कायाः निराकरणं कृतं भवतः। इदानीं तर्हि ताम् अन्विताभिधानवादिभिः या युक्तिः दत्ता तन्निराकरोति वैयाकरणः। वैयाकरणः वदति तन्न अनुकूलत्व व्यापारवाचकत्वमपि भवद्भिः तत् स्वीक्रियते। यदि एवं स्वीक्रियते तर्हि कर्त्राख्यातवत् कर्तरिकृत् इत्यतः एव तद्विधानलाभे भावे विधायकानुशासन वैयर्थापत्तेः तद्विरोधापत्तेश्च। अयं भावः पंक्ति भवद्भिः श्रुता, अयं भावः कि कर्त्राख्यातवत् पचति इत्यत्र किं कृतं, पचति इत्यत्र ति प्रत्ययेन व्यापाररूपः अर्थः तत्र भवद्भिः मीमांसकैः व्यापाररूपः अर्थः स्वीकृतः, भावनारूपः अर्थः स्वीकृतः। तत्र कर्तरिति पदं कुतः समागतं, तर्हि कर्तरिकृत् इति सूत्रात् ल कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रे कर्तृपदम् अनुकृष्यते, कर्तृपदम् आगच्छति। तर्हि कर्तृपदम् अत्र ल कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रे यदि कर्तृपदम् आगच्छति तस्य कर्तृरूप अर्थस्य मीमांसकानां मते कर्तृत्वम् अर्थः, कर्तृत्वं भावपरक निर्देशः वर्तते इति मीमांसकैः उक्तं। तो भावपरकः निर्देशः वर्तते, कर्तृत्वं व्यापारः अर्थात व्यापाररूपः अर्थः वर्तते। तर्हि व्यापाररूपे अर्थे लकारो विहितः तिङ् विहितः, अस्मात् कारणात् आख्यातस्य व्यापाररूपः अर्थः वर्तते। तेनैव प्रकारेण वैयाकरणः वदति कि जेन जतो हि कर्तरिकृत् इति सूत्रात् ल कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रे कर्तरिपदम् आगच्छति, तस्य यदि व्यापाररूपः अर्थः तत्र स्वीक्रियते तेनैव प्रकारेण किं भवति, तर्हि कर्तरिपदं तत्र कर्तरिकृत् इति सूत्रेपि वर्तते। तर्हि कर्ताख्यातवत् जेन प्रकारेण कर्तर्थकं यदाख्यातमस्ति, कर्तर्थकं यदाख्यातं तेन जेन प्रकारेण व्यापार भावनारूपः अर्थः बुध्यते तेनैव प्रकारेण कर्तरिकृत् तदेव कर्तरिपदं कर्तरिकृत् इति सूत्रेपि वर्तते, कर्तरिकृत् इति सूत्रेपि वर्तते। अतः तत्रापि व्यापारः रूपः अर्थः भविष्यति, अतः व्यापाररूपः अर्थः भविष्यति। तर्हि कर्तरिकृत् तर्हि व्यापारे अर्थे ध्वनि आगच्छति न? आगच्छति आगच्छति आगच्छति। नेपाल महोदयाः समागता आसन् तथा नमामि नमामि आचार्य।
तर्हि कर्तरिकृत् इत्यतः एव तद् विधानलाभे ततो हि कर्तरिकृत् इति सूत्रादेव कर्तृपदं समागतं। कर्तरि इति पदं व्यापारार्थस्य बोधकमस्ति। तेनैव प्रकारेण कर्तरिकृत् तदेव कर्तृपदं तत्र वर्तते, ततः एव समागतं, तदेव वर्तते। अतः तेनैव व्यापार रूपे अर्थे भावना रूपे अर्थे घय प्रत्ययो भविष्यति। तेनैव भाव रूप अर्थ भविष्यति। भावे इति अनुसार विधायक अनुशासन वैयर्था पत्ते भावे इत्यनेन घय प्रत्यय विधीयते भगवता पाणिनिना भावे अर्थे घय विधातुं भावे इति सूत्रं लिखितं। तर्हि भावे अर्थे घय प्रत्यय कर्तरि इत्यनेन कृत प्रत्ययो हि घय प्रत्यय कृत प्रत्यय अस्ति। तर्हि तेनैव सूत्रेण घय प्रत्ययः भावे अर्थे भविष्यति। भावे इति अनुशासनस्य वैयर्थापत्तिः स्यात्। तथा च तद्विरोधापत्तिश्च अत्र च हेत्वर्थे वर्तते। जतो हि कर्तरिकृत् इत्यनेनैव भावे अर्थे व्यापारे अर्थे घय प्रत्ययस्य विधानं भविष्यति। अतः जतो हि भाव इति सूत्रस्य वैयर्थापत्तिः अतः विरोधापत्तिः। अच अर्थः हेत्वर्थे यतः वैयर्था भाव इति सूत्रस्य वैयर्थापत्तिः अतः विरोधापत्तिः इति तात्पर्यं वर्तते। च इत्यस्य क्वचित् भाष्य विरोधापत्तेः इत्यपि पाठः वर्तते। भाष्य विरोधापत्तेः इति पाठः यदा वर्तते तदा इदं तात्पर्यमस्ति कृतविहितो भावः द्रव्यवत् प्रकाशते इति भाष्य विरोधापत्तिः इति तात्पर्यमादाय क्वचित् भाष्य विरोधापत्तिः इत्यपि पाठः वर्तते। अथ व्यापारोऽपि धात्वर्थ इति अभ्युपेयम् इति चेत् तर्हि धातुतः एव सकल व्यापार लाभ संभवेन आख्यातस्य पृथक् शक्तिकल्पने गौरवं स्यात्। गौरवमिति अयं भावः। यदि तदानीम् उच्यते कि अत्र धात्वर्थ कृदन्तस्थले व्यापारः धात्वर्थो भविष्यति, दिगन्तस्थले तु न भविष्यति। अत्र व्यापारो धात्वर्थ इति अभ्युपीयते अस्माभिः मीमांसकैः। तदानीम् उच्यते यदि अत्र धात्वर्थ व्यापारः यदि भवद्भिः स्वीक्रियते तर्हि कृदन्तस्थलेपि धातुः वर्तते, दिगन्तस्थलेपि धातुः वर्तते। तर्हि उभय साधारणेन अत्रापि धातुः तत्रापि धातुः। तर्हि धातोः एव सर्वत्रापि अर्थात् आख्यातस्थलेपि धातोरेव धातोः एव व्यापारार्थकत्वं स्यात्। तदानीं पृथक् शक्ति या भवद्भिः स्वीक्रियते तदानीम् अर्थात् आख्याते पृथक् शक्ति भवद्भिः स्वीक्रियते तेन गौरवं मन्ये स्यात्। अर्थात कृदन्तस्थले भवद्भिः तत्र भवद्भिः मीमांसकैः यदि धात्वर्थ व्यापारोऽपि धात्वर्थ स्वीकृतः स्यात् तर्हि तिङन्तस्थलेपि व्यापारः धात्वर्थ। तर्हि अत्र धात्वर्थ तत्रापि धात्वर्थ तिङन्तस्थलेपि धात्वर्थः स्यात्। तेन यदि आख्यातार्थः तत्र स्वीक्रियते तेन पुनः तत्र शक्तिकल्पने गौरवम् इति। पचति इत्यस्य पाकं करोति इति विवरणात्मा करोतिर्धातोरेव व्याख्यानम्। इदानीम् उच्यते कि पचति इत्यस्य पाकं करोति इति विवरणात्मा। पचति इत्यस्य विवरणं किमस्ति? विवरणं व्याख्यानं। पचति इत्यस्य व्याख्यानं पाकं करोति। पचति इत्यस्य विवरणं पाकं करोति। तर्हि करोति इति यद् विवरणम् अस्ति तद् विवरणम् अनेन हेतुना यतो हि भावे इति सूत्रस्य वैयर्थापत्तिः। तथा च गामो गमनुमान् इति दोषः दत्तः। पाको विद्यते इति अनापत्तिः। तथा च पाको भवति इति अनापत्तिः इति दोषः दत्तः। तैः सर्वैः किं आगतं यत् करोति इति विवरणं धातोरेव वर्तते, व्याख्यानं न तसौतिना इति तात्पर्यं वदति भट्टः। यत् पचति इत्यनेन पाकं करोति इति यद् विवरणं प्रतिपाद्यते तद् विवरणं करोति धातोरेव वर्तते। करोति इति विवरणं धातोरेव वर्तते। अतस्तदपि अर्थात् तदपि विवरणं पाकं करोति इति व्यापारार्थक विवरणं दृष्ट्वा
आख्यातार्थ व्यापारः इति इत्यपि वक्तुं न शक्यते इति भावः। अर्थात तदपि अर्थात तद्विवरणमपि आख्यातार्थत्वं व्यापारस्य इति वक्तुं न शक्यते इति मीमांसकोक्तं बाधकम् उद्धरस्तन्मतं दूषयति न तु इत्यादिना न इति मीमांसकै यदुक्तं पाकं करोति इति विवरणम् आख्यातस्य वर्तते अतः तदपि विवरणं तदपि विवरणम् अतः आख्यातार्थ व्यापारः इति वक्तुं न शक्यते इति मीमांसकै यदुक्तं तत् बाधकं वदति न तु इत्यादिना न तु व्याख्यानं न त्वसौ तिङामित्यनेन बाधकं वदति यत् तिङामि इत्यस्य करोति इति व्याख्यानं नास्ति तस्मात् करोति धातुः स्यात् व्याख्यानं न त्वसौ तिङाम् न त्वसौ तिङाम् अर्थात् नासौ तिङाम् व्याख्यानं लिखति नासौ तिङाम् व्याख्यानं कथं तदानीम् अग्रे उच्यते यदि तिङाम् व्याख्यानं पक्वान् इत्यादौ अनन्वयापत्ते पक्वान् कृतवान् पाकं किं कृतं इत्यपि पक्वान् इत्यादौ अनन्वयापत्तिः इदानीम् अनन्वयापत्तिः प्रतिपाद्यते पक्वान् इत्यादौ अनन्वयापत्तिः अर्थात् पक्वान् इत्यत्र इत्यस्य विवरणमस्ति पाकं कृतवान् पक्वान् इत्यत्र अंशद्वयम् एकः प्रकृत्यंशः अपरश्च प्रत्ययांशः प्रकृत्यंशेन तत्र भवद्भिः मीमांसकैः पाकम् उच्यते पाकम् अर्थात् कर्म उच्यते फलं व्यपदेशवद्भावेन अत्र इदानीं फलं व्यापाराश्रय उच्यते व्यापाराश्रयत्वम् आरोप्यते अत्र आरोपित व्यापाराश्रयत्वमादाय कर्म अत्र प्रतिपादितं पाकं कृतवान् इत्यत्र कौण्डभट्टेन कि पाकमिति कर्म अस्ति व्यपदेशवद्भावेन पाकमिति फलमपि कर्म व्यपदेशवद्भावेन अर्थात जेन प्रकारेण देवदत्तः तण्डुलं पचति इत्यत्र फलाश्रय मुख्य फलाश्रय तण्डुलः वर्तते तर्हि मुख्यवत् अत्रापि आरोप्यते अर्थात अत्र फलाश्रयत्वम् आरोप्यते फलाश्रयस्य आरोपं कृत्वा पाकम् इत्यनेन कर्मरूपः अर्थः बोध्यते पक्वान् इत्यत्र पाकम् इत्यनेन कर्मरूपः अर्थः बोध्यते तथा च अक्तौ तु प्रत्ययेन प्रत्ययांशेन कर्तृरूपः अर्थः बोध्यते तर्हि अत्र किम् आयातम् अत्र पाकम् इत्यनेन कर्मरूपः अर्थः समागतः अक्तौ तु इत्यनेन कर्तृरूपः अर्थः समागतः तर्हि अत्र कर्ता कर्म वर्तते कर्ता कर्म किमस्ति कारकमस्ति कर्ता कर्तृकारकमस्ति कर्म कारकमस्ति कारक अत्र तु व्यापाररूपः अर्थः नास्ति तर्हि व्यापाररूपः अर्थः नास्ति तर्हि अत्र व्यापारः तर्हि अत्र व्यापारार्थकः कर्तृप्रत्ययस्यैव असम्भवापत्तिः अर्थात् पाक कर्म कर्तुर्मध्ये अन्वयोग्यता नास्ति परस्पर अन्वयोग्यता न वर्तते ततोहि कारकस्य अन्वयोग्यता क्रियायाः अन्वयोग्यता कारकस्य वर्तते अतः अत्र पाककर्त्रोः अत्र प्रकृत्यर्थ प्रत्ययार्थयोः कर्तृकर्मणोर्मध्ये अन्वययोग्यता नास्ति यतोहि व्यापाररूपः अर्थः प्रतिपाद्यते एव न भवद्भिः तत्र भवद्भिः मीमांसकैः अतः पक्वान् इत्यादौ अनन्वयापत्तिः तदेव उच्यते अयं भावः इत्यनेन तदेव प्रतिपाद्यते अयं भावः प्रकृतिप्रत्ययौ सहार्थं ब्रूतस्तयोः प्रत्यार्थः प्रधानम् प्रकृतिप्रत्ययौ सहार्थं ब्रूतः इदानीं पक्वान् इत्यादौ अनन्वयापत्ति तस्य भावं प्रतिपादयति कौण्डभट्टः यत् प्रकृतिप्रत्ययौ सहार्थं ब्रूतस्तयोः प्रत्यार्थः प्राधान्यं सहार्थं ब्रूतः यत्र पाठः अस्ति मन्ये सार्थं ब्रूतः इति स्यात् सार्थं ब्रूतः तत् प्रकृतिप्रत्ययौ सार्थं ब्रूतस्तयोः प्रत्यार्थः प्रधानम् सार्थ अत्र अयं नियमः वर्तते अस्मिन् माने प्रकृतिप्रत्ययौ यदि सः उच्यते तयोर्मध्ये जः प्रत्यार्थः भवति
तस्यैव प्राधान्यं भवति। यथा पाचकः इत्यत्र पच धातुना विकृति रूपः अर्थः उच्यते, अक्तौ रबुल प्रत्ययेन कर्तृरूपः अर्थः बोध्यते, अतः कर्तु प्राधान्यं विक्लित्यनुकूल व्यापारवान कर्ता इत्यर्थः बोध्यते। तर्हि कर्तु प्राधान्यं भवति। तर्हि प्रकृति प्रत्ययसार्थं यत्र उच्यते तत्र प्रत्यार्थस्य एव प्राधान्यं भवति। एवमेव तर्हि अत्र मध्ये नियमस्वरूपे एका शङ्का आगच्छति यत् प्रकृतिप्रत्ययसार्थं ब्रूतः तर्हि सः शब्दस्य प्रयोगः वर्तते। तर्हि सः शब्दस्य प्रयोगः वर्तते तर्हि एकं सूत्रमस्ति सहयुक्ते अप्रधाने। सहयुक्ते अप्रधाने इत्यनेन अत्र सार्थेन ब्रूतः अर्थशब्दात् तृतीया कथनं प्रकृतिप्रत्ययौ सार्थेन ब्रूतः इत्यर्थ इति अनेन प्रकारेण कथं न नियमस्वरूपम् उक्तं। तदानीम् उच्यते कि सहयुक्ते अप्रधाने इत्यनेन जायमाना तृतीया विभक्ति वर्तते, सा पदमाश्रित्य जायमाना विभक्ति वर्तते। अतः सा च तृतीया विभक्ति उपपद विभक्ति अस्ति। अर्थात् सहयुक्ते अप्रधाने इत्यनेन विधीयमाना विभक्ति उपपद विभक्ति वर्तते। तथा च अत्र ब्रूधात्वर्थ फलाश्रयमादाय फलाश्रय रूपकर्मत्वम् आदाय कर्म द्वितीया इत्यनेन द्वितीया विभक्ति या वर्तते, सा च द्वितीया विभक्ति कारक विभक्ति वर्तते। अतः उपपद विभक्ति कारक विभक्तिर्बलीयसी इति नियमेन अत्र कारक विभक्तिर्बलवत्वात् अर्थम् इत्यत्र द्वितीया विभक्ति ब्रूधात्वर्थ फलाश्रयत्वात् अत्र द्वितीया विभक्ति। अतः प्रकृति प्रत्ययसार्थं ब्रूतः इति लिखितं। तर्हि अनेन किम् आयातं? तनेन आयातं कि विशेषतया प्रकृतिप्रत्ययसार्थं ब्रूतः तयोः प्रत्यार्थस्य प्राधान्यम् इत्यनेन आगच्छति कि विशेषतया प्रकृत्यर्थप्रकारकबोधे तदुत्तरप्रत्ययजन्योपस्थितिर्हेतुः इति कार्यकारणभावः फलितः। अयं भावः अर्थात् विशेषता संबंधेन विशेषत्वेन अर्थात् प्रत्यार्थस्य विशेषत्वं प्रकृत्यर्थस्य विशेषणत्वं। तर्हि प्रकृत्यर्थ विशेषणं भवति। तथा पाचकः इत्यत्र मया पाचकः इति उदाहरणं दत्तं। तत्र लघु प्रत्ययार्थः कर्ता यः वर्तते सः कर्ता एव प्रधानभूतः वर्तते, प्रकृत्यर्थः विशेषणीभूतः वर्तते। विक्लित्य पाचकः इत्यनेन विक्लित्यनुकूल व्यापाराश्रय कर्ता इत्यर्थः बोध्यते। कर्तु सर्वान्ते यः विशेष्यः भवति तस्य उच्चारणं क्रियते। तर्हि विशेष्यस्य कर्तु अन्ते उच्चारणं कृतम्। अस्मात् कारणात् अवगन्तव्यं विक्लित्यनुकूल व्यापाराश्रय कर्ता स्थूलबुद्ध्या मया उच्यते। तदानीं ये स्थूल बुद्धिमन्तः छात्राः सन्ति तेषां कृते मया एवम् उक्तं यत् अन्ते विषये कर्तृपदम् उपात्तमस्ति, अतः विशेषत्वं कर्तु अवगन्तव्यं भवद्भिः सर्वैः। तर्हि किम् आयातं? प्रकृत्यर्थस्य प्रकारत्वं प्रत्यार्थस्य विशेषत्वं। तर्हि प्रकृत्यर्थप्रकारकबोधं प्रति किं कारणं? यत्र प्रकृत्यर्थः तत्रैव प्रकृत्यर्थः प्रकारः भवति यत्र प्रत्ययजन्य उपस्थितिर्भवति। तर्हि प्रकृत्यर्थप्रकारकबोधं प्रति तदुत्तर अर्थात् प्रकृत्युत्तर प्रत्ययजन्योपस्थितिः कारणं। प्रत्ययजन्य उपस्थितिः यदि स्यात् तदानीम् एव प्रकृत्यर्थप्रकारकबोधः अङ्गीक्रियते। प्रकृत्यर्थप्रकारकबोधः स्वीक्रियते, प्रकृत्यर्थप्रकारकबोधः स्वीक्रियते यदि प्रकृतेः अनन्तरं प्रकृतेः उत्तरं प्रकृतिपदनिष्ठ वृत्तिज्ञानाधीन उपस्थितिः कस्यचित् अर्थस्य स्यात् तदानीमेव प्रकृत्यर्थप्रकारो भवति इति तात्पर्यं वर्तते। तर्हि प्रकृत्यर्थप्रकारकबोधं प्रति तदुत्तरप्रत्ययोजन्योपस्थितिः हेतुः इति कार्यकारणभावः फलितः। प्रकृतिप्रत्ययसार्थं ब्रूतः तयोः प्रत्यार्थस्य प्राधान्यम् इत्यनेन आयातं यत् प्रकृत्यर्थप्रकारकबोधं प्रति तदुत्तरप्रत्ययजन्योपस्थितिः हेतुः इति कार्यकारणभावः आगच्छति, फलतः आगच्छति। तथा च किं भवति? तथा च पक्वमान् इत्यत्र तर्हि पक्वमान् इत्यत्र पाकः कर्मकारकं व्यक्तिस्य भावना उच्यते। यतोहि तथा
आचार्यैः राजधर्मस्य महोदयेन उक्तं पाकफलमस्ति, किन्तु अत्र आतिदेशिक फलाश्रत्वमादाय फलाश्रत्वमादाय पाकः कर्मकारकम् इत्युच्यते। अतः पाकः कर्मकारकम्, अक्तौ तु प्रत्ययार्थः कर्तिकारकम्। यतोहि कर्तरि कृति इत्यनेन अक्तौ तु प्रत्ययः विधीयते कर्तरि अर्थे। अतः अक्तौ तु प्रत्ययस्य जस्मिन् अर्थे ज प्रत्ययः स अर्थ एव तत्प्रत्ययार्थः। अक्तौ तु प्रत्ययः कर्तरि कृति सूत्रानुरोधात् कर्तरि अर्थे अक्तौ तु प्रत्ययः, अतः अक्तौ तु प्रत्ययस्य कर्तृरूप अर्थः भवति। अतः अक्तौ तु प्रत्ययार्थः कर्तिकारकम्। तर्हि तयोः कर्म कर्तिकर्मणोः कर्तिकारकयोः परस्पर अन्वयः न स्यात्, अनन्यापत्तिः उच्यते। भगवान् इत्यत्र अनन्यापत्तिः यद् उच्यते न, तदेव अत्र प्रतिपाद्यते। यत्र प्रकृतिभागेन कर्म उच्यते तथा च प्रत्ययभागेन कर्ता उच्यते, अत्र व्यापारः अस्त्येव नहि, तर्हि कथं तयोर्मध्ये अन्वययोग्यता नास्ति? तर्हि कारकान्वय योग्यता क्रियायां वर्तते, कारकान्वय योग्यता क्रियायां वर्तते, अत्र क्रिया तु नास्ति, तर्हि कथम् अत्र स्यात्? तदानीं तर्हि अत्र उभयोः प्रकृत्यर्थ प्रत्ययार्थयोः अनन्वय आपत्तिरूपः दोषः दत्तः अत्र कौण्डभट्टेन। तयोश्च, तयोः अर्थात् तदेव उपस्थाप्यते, तयोश्च अर्थात् कर्म कर्तृकारकयोः, तयोः कर्तृकर्मकारकयोः अरुणाधिकरणोक्तरीत्या भक्षमाण अस्मद्रीत्या च अन्वया संभव इति अयं भावः। इदं कौण्डभट्टः वदति, इदं वक्तुमिच्छति कौण्डभट्टः, यत् अरुणाधिकरणोक्तरीत्या मीमांसकैः अरुणाधिकरणारम्भः कृतः। तत्र एकं वाक्यम् आगच्छति, अरुणया पिङ्गाक्ष्या एकहायन्या सोमं क्रीणाति। तर्हि अरुणया पिङ्गाक्ष्या एकहायन्या सोमं क्रीणाति, तर्हि आरुण्यं किमस्ति? आरुण्यं गुणः वर्तते। अरुणया इत्यत्र तृतीया विभक्ति वर्तते। तर्हि अरुणया इत्यत्र तृतीया विभक्ति, तृतीया कस्मिन् अर्थे तृतीया विभक्ति? तर्हि करणे अर्थे तृतीया विभक्ति। तर्हि करणे अर्थे तृतीया विभक्ति, तर्हि तृतीया कः अर्थः उपस्थाप्यते? तर्हि जस्मिन् अर्थे ज प्रत्ययः स अर्थः एव तस्य प्रत्ययस्य भवति। तर्हि करणे अर्थे अत्र तृतीया विभक्ति वर्तते, अतः तृतीया विभक्ते करणरूप अर्थः, तर्हि तृतीयया करणरूप अर्थः उपस्थाप्यते। तर्हि करणकारकम् अस्ति, कारकस्य कुत्र अन्वयः? कारकस्य क्रियायाम् अन्वयः भवति, कारकस्य क्रियायाम् अन्वयः भवति। तर्हि क्रीणाति क्रियायाम् अरुणया पिङ्गाक्ष्या एकहायन्या सोमं क्रीणाति, तर्हि क्री धात्वर्थः क्री इत्यनेन ग्रहणक्रिया उच्यते। तर्हि आरुण्यं यदस्ति तद् गुणः वर्तते, गुणश्च अमूर्तः। तेन तर्हि अमूर्तपदार्थे यः मूर्तः पदार्थो भवति तेन क्रयणं कर्तुं शक्यते। यथा द्रव्यम् अस्ति, द्रव्येण क्रेतुं शक्यते, अथवा यत् किञ्चित् धान्यादिकं दत्वा वस्त्रं क्रीणाति, तर्हि धान्येन वस्त्रं क्रीणाति, तर्हि तत्र द्रव्येण क्रयणं भवितुमर्हति। द्रव्यं मूर्तपदार्थः, यः मूर्तपदार्थो भवति तेन क्रयणक्रिया भवितुमर्हति। अत्र आरुण्यं गुणः अमूर्तपदार्थः, तर्हि अमूर्तपदार्थेन क्रयणक्रिया कथं सम्भवति? तदानीं मीमांसकैः किं कृतम्? अरुणाधिकरण प्रकरणस्य आरम्भः कृतः, यत् स्ववाक्योपात्तद्रव्ये एव अन्वयः। तर्हि पिङ्गाक्षी इति द्रव्यवाचकं पदमस्ति। पिङ्गाक्षी इति द्रव्यवाचकं पदं कथमस्ति? तर्हि जहत्स्वार्थावृत्तिः स्वीक्रियते, अस्मात् कारणात् जहत्स्वार्थावृत्त्या पिङ्गाक्षी द्रव्यवाचकं पदमस्ति। तर्हि तत्र अन्वयो भवति, किन्तु पश्चात् अन्वयो भवति। अत्र यत् प्रतिपाद्यमस्ति तत् प्रतिपाद्यते। वदतु नाम अत्र अनन्वयापत्ति कथं? तर्हि तत्र आरुण्यं गुणः वर्तते, तर्हि गुणस्य करणकारकत्वम् उक्तं, तर्हि
अमूर्तेन क्रयण क्रिया संभवति किम न संभवति। तर्हि येन प्रकारेण तत्र अन्वयापत्ति अन्वयः नास्ति द्रव्य क्रियायाम् अमूर्तस्य पदार्थस्य च द्वयोर्मध्ये येन प्रकारेण अन्वयोग्यता तत्र नास्ति तेनैव प्रकारेण अत्रापि अन्वया संभवः इति भावः। तेनैव येन प्रकारेण अणुना तत्र आरुण्यस्य क्रयणक्रियायाम् अन्वयः भवितुं न शक्यते इति क्रिया अरुणाधिकरणस्य आरम्भः कृतः अन्वयानुपत्त्या तेनैव प्रकारेण अत्रापि अन्वयः न सम्भवति इति सादृश्यं दत्तम्। अरुणाधिकरणोक्तरीत्या अन्वयः सम्भवः। तथा च वक्ष्यमाण अस्मद्रीत्या अस्मात् सुबर्थ प्रकरणे उच्यते। वक्ष्यमाण अस्मद्रीत्या किम् उच्यते यत् कारकस्य कुत्र अन्वयः कारकस्य क्रियान्वयी कारकं भवति तर्हि कारकस्य क्रियायामेव अन्वयः। तर्हि अत्र क्रिया नास्ति तर्हि वक्ष्यमाण अस्मद्रीत्या क्रियान्वयित्वं कारकत्वम् इति वक्ष्यमाण अस्मद्रीति वर्तते तया रीत्या अत्र क्रिया नास्ति। पक्वान् इत्यत्र तिङन्त आख्यातपदं नास्ति। आख्यातार्थ भावना भवद्भिः तत्र भवद्भिः मीमांसकैः अङ्गीक्रियते। अस्मात् कारणात् आख्यातपदं नास्ति तर्हि भावना नास्ति। तर्हि भावनायाः अभावे तयोर्कर्तृकर्म तर्हि अत्र योग्यतायाः अभावात् योग्यता क्रियात्वरूपयोग्यतायाः क्रिया नास्ति तर्हि योग्यतायाः अभावात् अत्र अन्वया संभवः। कर्तृकर्मद्वयोः कारकयोर्मध्ये साक्षात् अन्वयो न भवति अपि तु कर्तृद्वारकमेव अन्वयो भवितुम् अर्हति। तत्र क्रियाद्वारकमेव अन्वयः भवितुम् अर्हति। तर्हि क्रिया मीडिएटर रूपेण माध्यम रूपेण अवश्यं स्यात् इति भावः। तदेव उच्यते कि अरुणाधिकरणोक्तरीत्या भक्ष्यमाणस्मद्रीत्या च अन्वयः सम्भवः। कर्तृकर्म कारकयोर्मध्ये अन्वयः न सम्भवति इति तदेव उच्यते। प्रकृतिप्रत्ययार्थयोः अन्वय नियमस्यैव अभावे प्राधान्य बोधक उक्त कार्य कारण भावः। तर्हि अत्र उच्यते कि तत्र भवद्भिः मीमांसकैः उच्यते यत् प्रकृतिप्रत्ययौ सारसम्भूतः तयोः प्रत्यार्थस्यैव प्राधान्यबोधक नियमः भवद्भिः उपस्थाप्यते। तर्हि अत्र प्रकृतिः अपि वर्तते प्रत्ययो अपि वर्तते। तर्हि प्रकृतिपदेनापि कश्चन अर्थः बुध्यते प्रत्ययपदेनापि कश्चन अर्थः बुध्यते। तर्हि प्रकृतिप्रत्यय तर्हि अत्र अन्वय नियमस्यैव अभावः वर्तते। कर्तिकारकयोर्मध्ये अन्वयस्य अभावः वर्तते। अस्मात् कारणात् यदि अत्र अन्वयाभावः तर्हि प्राधान्य अन्वय नियमे न भवद्भिः प्रकृतिप्रत्ययौ सारसम्भूतः तयोः प्रत्यार्थस्य प्राधान्यम् अर्थात् प्रकृत्यर्थप्रकारकबोधं प्रति तदुत्तर प्रत्ययजन्योपस्थितिः हेतुः इति कार्यकारणभावः भवद्भिः कल्पितः। तत् प्राधान्यबोधक कार्यकारणभावः अन्वयाभावात् न सम्भवति इति भावः। अन्वययोग्यता नास्ति अतः तन्नियमोऽपि न सम्भवति। इदानीं किं क्रियते? इदानीं मीमांसकैः अपरा युक्तिः दीयते। मीमांसकैः दीयते यत् इदानीमपि अस्माकं पार्श्वे युक्तिः वर्तते आख्यातार्थ भावना स्यात्। तदानीम् उच्यते कि भवद्भिः उक्तम् इदानीं यावत् भवद्भिः उक्तं कि पक्वमान् इत्यत्र प्रकृत्यर्थेन कर्मकारकं प्रत्यार्थेन कर्तिकारकं तयोः उभयोः कारकयोर्मध्ये अन्वयः नास्ति अन्वययोग्यता नास्ति अन्वयः नास्ति। अस्मात् कारणात् प्राधान्यबोधकः च कार्यकारणभावः भवद्भिः परिकल्पितः। यत् प्रकृत्यर्थप्रकारकबोधं प्रति तदुत्तर प्रत्ययजन्योपस्थितिः कारणमिति कार्यकारणभावः प्राधान्यबोधकः कार्यकारणभावः यः प्रकल्पितः भवद्भिः स इदानीमपि सम्भवति। पक्वमान् इत्यत्रापि अन्वयः सम्भवति। कथं सम्भवति? तदानीं मीमांसकैः अपरा युक्तिः दीयते। न चैतन्येन शङ्का क्रियते।
पूर्वपक्षः उपस्थाप्यते यत् इदानीं तयोर्मध्ये अन्वयः भावः अस्ति इति वक्तुं न शक्यते। तयोर्मध्ये अन्वयः इदानीमपि अस्माभिः मीमांसकैः कर्तुं शक्यते। कथं कर्तुं शक्यते? न च सम्बन्धमात्रम् उक्तं च श्रुत्याधात्वर्थभावयोः तदेकांशनिवेशे तु व्यापारो अस्या न विद्यते। अयं भावः अस्ति कि सम्बन्धमात्रम् उक्तं च श्रुत्या, श्रुति भवति तत्र षट् प्रमाणानि दत्तानि सन्ति। श्रुतिलिङ्गवाक्यप्रकरणस्थान समाख्य स्थान इत्यादि रूपेण षट् प्रमाणानि दत्तानि सन्ति। तर्हि पूर्वस्य बलवत्वं वर्तते, श्रुतेः सर्वाधिकापेक्षया बलवत्वं श्रुतौ वर्तते। श्रुति इत्यनेन निरपेक्षोरवः श्रुतिः, निरपेक्षोरवः श्रुतिः अर्थात् प्रमाणान्तर निरपेक्षः, जस्य कृते प्रमाणान्तरस्य आवश्यकता नास्ति तादृशः जस् रवः शब्दः वर्तते स श्रुतिपदवाच्यः भवति। तर्हि अत्र श्रुतिपदेन तर्हि ज्योतिष्टोमेन स्वर्गकामो यजेत इति एकं वाक्यं वर्तते। ज्योतिष्टोमेन स्वर्गकामो यजेत। तर्हि अत्र यज धातु यजेत इति श्रुति वर्तते, यजेत इति श्रुत्या। तर्हि यजेत इति इत्यनेन भावार्थाधिकरणे मीमांसकैः एकं वाक्यं जेन प्रकारेण अरुणाधिकरणोक्तरि अरुणाधिकरणारम्भे अरुणया पिङ्गाख्या एकहायन्या इत्यादि इत्यादि उक्तं तेनैव प्रकारेण मीमांसकैः भावार्थाधिकरणे ज्योतिष्टोमेन स्वर्गकामो यजेत इति वाक्यम् उपस्थापितं। तर्हि यजेत इति श्रुत्या, यजेत इति श्रुत्या धात्वर्थभावयोः अत्र यजेत इत्यनेन इत्यत्र द्वौ वंशौ वर्तेते। यज इति प्रकृतिभागः, प्रकृत्यंशः, और त इति तिङ् इति प्रत्ययभागः। प्रकृतिभागेन किमुच्यते? यागरूप फलम् उच्यते। प्रत्ययभागेन किमुच्यते? प्रत्ययभागेन भावना उच्यते। प्रत्यांशेन भावना उच्यते यजेत इत्यत्र। तर्हि ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यत्र किं भवति? तत्र मीमांसकैः किं कृतं? तत्र मीमांसकैः अत्र स्वर्गकामो स्वर्गकामपदवाच्यं यत् यः स्वर्गः वर्तते तस्य स्वर्गस्य भावनायाम् अन्वयः कृतः अस्ति। तत् मीमांसकैः यत् भावनायां कुत्र भावनायां कस्य अन्वयः? यागरूपफलस्य यागरूपफलस्य न कृतं तत्र मीमांसकैः। तत्र अन्वयः कृतः स्वर्गरूपस्य सुखरूपत्वात्। स्वर्गः सुखरूपमस्ति, अस्मात् कारणात् स्वर्गस्य स्वर्गरूपफलस्य भावनायाम् अन्वयः मीमांसकैः कृतः। तत्र तदानीं तत्र केनचित् आक्षेपः कृतः यत् यजेत इति श्रुत्या तत्र यज धातुना यागरूपफलम् उपस्थाप्यते, त इत्यनेन भावना उपस्थाप्यते। तर्हि याग धात्वर्थ यागस्य भावना अन्वयः कथं भवद्मीमांसकैः कथं न तत्र भवद्मीमांसकैः न कृतः? याग रूप धात्वर्थस्य तथा किमर्थ भावनायाम् अन्वयः भवद्मीमांसकैः कथं न कृतः? इदानीम् उच्यते। तर्हि श्रुतिलिङ्गवाक्यप्रकरण श्रुत्या सह विरोधः भवति। यत् श्रुत्या सह अर्थात् प्रकृत्यर्थस्य प्रत्यार्थे अन्वयः, प्रत्यार्थस्य प्रकृत्यर्थे अन्वयः। तर्हि अत्र भवद्भिः तथा न कृतम्। इदानीं तत्र मीमांसकैः किं कृतं? तत्र मीमांसकैः सम्बन्ध सामान्य प्रतिपादितं यत् श्रुत्या सह श्रुत्या विरोधो न भवेत्। यजेत इति श्रुत्या विरोधो न भवेत्। तदर्थं याग संबंधी भावना इति सामान्यः तत्र अन्वयः कृतः, सामान्येन अन्वयः कृतः। विशेष रूपेण अन्वयः न कृतः। यागानुकूला भावना
अनुकूलत्व संबंधेन अनुकूलत्व रूप जनजनक भाव रूप संबंधेन विशेष संबंधेन अन्वयः तत्र न भीतः। याग संबंधी भावना संबंधिनी भावना याग संबंधी भावना इत्येव तत्र अन्वयः तत्र भीतः। तत्र तर्हि श्रुत्या सह विरोधं परिहर्तुं तत्र मीमांसकैः किं कृतं या सामान्येन संबंध सामान्यं तत्र उक्तं यजेत इति श्रुत्यंशेन किं कृतं संबंध सामान्यम् उक्तं। तत्र याग संबंधिनी भावना यागानुकूला भावना नहीं याग संबंधिनी भावना इति प्रतिपादितं। तदानीं तेन प्रतिपादितं तत् श्रुत्या सह विरोधो नास्ति तदेव प्रतिपाद्यते अनेन श्लोके अस्मिन् श्लोके कि संबंध मात्रम उक्तं च श्रुत्या धात्वर्थ भावयोः प्रकृत्यर्थ प्रत्ययार्थयोः तप्रत्यार्थ भावस्य तथा च यज प्रकृत्यर्थ धात्वर्थस्य यागस्य संबंध मात्रम उक्तं सामान्य संबंध मात्रम उक्तं याग संबंधिनी भावना इत्येव तत्र उक्तं। तथा च तदेकांशनिवेशे तु व्यापारो अस्या न विच्यते एतेन एतद् जातं यद् वैयाकरणे यदुच्यते यत् कारका तत्र कारके अन्वयो नास्ति क्रियायाम् अतएव अनन्वयापत्तिः स्यात् तदर्थम् उपपादयितुं कथयति सम्बन्धमात्रेण क्रियायाम् अन्वयः अस्ति तथा संबंध अब प्रतिपाद्यते अनेन संबंध प्रतिपाद्यते इच्छति प्रकृत्यर्थ पक्वमान इत्यत्र प्रकृत्यर्थ पाकं कर्मकारकं प्रत्यार्थ कर्तिकारकं तयोः द्वयोर्मध्ये सामान्य संबंध वर्तते अर्थात पाक संबंधी व्यापार पाक संबंधी कर्ता इत्येव उच्यते। जन्मजमक सामान्य संबंध उपस्थाप्यते कर्म कर्तिकारकयोर्मध्ये सामान्य संबंधः वक्तुमर्हति सामान्य पाक संबंधी कर्ता इति वक्तुं शक्यते। तथा तत्र याग संबंधिनी भावना सामान्य संबंध बुध्यते सामान्य संबंध विशेष संबंध न बुध्यते तत्र सामान्य संबंध बुध्यते जनजनक भाव रूप विशेष संबंध तत्र न बुध्यते। तेनैव प्रकारेण अत्रापि सामान्य संबंध उभयोः मध्ये प्रतिपादयितुं शक्यते यत् सामान्य उभयोः मध्ये सामान्य संबंधः वर्तते अर्थात् पाक संबंधी कर्ता इति तात्पर्यम् अस्ति। अत्रापि सामान्य संबंधेन अन्वयः कर्तुं शक्यते। तेन प्रकारेण यजेत इत्यत्र स्वर्गस्य अन्वयो भवति भावनायां किन्तु श्रुत्या सह विरोधो मा भूत् तदर्थं किं कृतं तदर्थं याग संबंधी भावना इति सामान्येन अन्वयः सामान्य संबंधमादाय अन्वयः विहितः। विशेष संबंध जनजनक भाव संबंध स्वर्गेन सह वर्तते तत्र अतः स्वर्ग उत्पाद्यते स्वर्ग रूप फलम् उत्पाद्यते तत्र उभयो तयोर्मध्ये अस्ति विशेष संबंधः तत्र तेनैव प्रकारेण अत्रापि सामान्य संबंधः कर्मकारकयोः मध्ये वर्तते विशेष संबंधः क्रियया सह वर्तते इति प्रतिपादयितुम् इच्छति मीमांसकः किन्तु पूर्वपक्ष रूपेण तदेव उच्यते। संबंध मात्रम् उक्तं च श्रुत्या धात्वर्थ भावयोः श्रुत्यार्थात् यजेत इति श्रुत्या धात्वर्थ भावयोः प्रकृत्यर्थ प्रत्ययार्थयोः यथा संबंध मात्रम् उक्तं श्रुत्यार्थात् यजेत इति श्रुत्या प्रकृत्यर्थ प्रत्ययार्थयोः धात्वर्थ भावयोः संबंध मात्रम् उक्तं संबंध सामान्यं यथा तत्र उक्तं तदेकांश निवेशे तदेकांश माने तस्य एकः च अंशः तस्य माने तस्य संबंध सामान्यस्य एकः च विशेषः अंशः तस्मिन् निवेश अर्थात् बोधने तदेकांश निवेशे तस्य च एकः अंशः तस्य संबंध सामान्यस्य विशेषः च एकः अंशः तद् बोधने
व्यापारो अस्या न विद्यते। अस्या मने अस्या श्रुते यजेत इति श्रुते है, यजेत इति श्रुते है व्यापारः नास्ति। यजेत इत्यनेन व्यापार यजेत इति श्रुत्या संबंध विशेषम संबंध विशेषः वक्तुं न शक्यते इति भावः वर्तते। अर्थात तदेकांश निवेशे तु व्यापारो अस्या न विद्यते। भावमन्ये स्पष्टमस्ति। सत्यं सत्यं तेनैव प्रकारेण अत्रापि पाक पक्वान् इत्यत्रापि प्रकृत्यर्थ प्रत्ययार्थयोः मध्ये सामान्यं सम्बन्धम् उक्त्वा सम्बन्ध सामान्यं प्रतिपाद्यते। संबंध सामान्यं भवति अर्थात अन्वयः संभवति। अन्वयः संभवति चेत् तर्हि प्रकृत्यर्थ प्रकारक बोधं प्रति तदुत्तर प्रत्ययजन्य उपस्थिति का कारणमिति कार्य कारण भावोपि प्रत्यार्थ बोधन प्राधान्य बोधक कार्य कारण भावोपि भवितुमर्हति। अत्र जेन प्रकारेण संबंध सामान्यमादाय अस्माभिः अन्वयः विहितः तेनैव प्रकारेण तत्रापि पक्वान् इत्यत्रापि अन्वयो भविष्यति, तद्दोषः नास्ति इति भट्टपादोक्तरीत्या भट्टमीमांसकैः यत् प्रतिपाद्यते यदुक्तं तया रीत्या संबंध सामान्येन कारकाणाम् अन्वयः संख्यः न च इत्यस्य अत्र अन्वयः कर्तव्यः। न च संख्यः अर्थात् न संख्यः इति शङ्का कर्तुं संबंध सामान्येन अन्वयः कर्तुं शक्यते किं? संबंध सामान्येन अन्वयः कर्तुं शक्यते इति न संख्यः इति वक्तुं न शक्यते इति भावः। कथं तदेव उच्यते संबंध सामान्येन कारकाणाम् अन्वयः संख्यः तदानीम् उच्यते इति न संख्यः। कथं? योग्यता विधात् अन्वय प्रयोजक रूपवत्वस्य तथात्वात्। अयं भावः कि कारक संबंध सामान्येन अन्वयं विधाय प्राधान्य बोधक कार्य कारण भावः स्यात् तदानीम् उच्यते संबंध सामान्येन यदि अन्वयः भवद्भिः क्रियते तर्हि अन्वय प्रयोजक रूप योग्यता विधात् अर्थात योग्यता नास्ति तथा योग्यता नास्ति। संबंध साम माने अन्वय योग्यता नास्ति। अन्वय योग्यता कुत्र वर्तते? तर्हि कारकाणाम् अन्वय योग्यता कारकस्य क्रियायाम् अस्ति। क्रियायाः अन्वय योग्यता कारके वर्तते। अतः योग्यता विधात् अर्थात योग्यता तथा योग्यता नास्ति। अत्र कर्ति का तत्र यजेत इत्यत्र भवितुमर्हति। यजेत इत्यत्र भवेन्नाम या यतो हि तत्र यज इति धात्वर्थः वर्तते। धात्वर्थे अन्वयः तथा च प्रत्यार्थः वर्तते। तर्हि तत्र अन्वयः करोतु नाम, किन्तु अत्र योग्यता पक्वान् इत्यत्र योग्यता नास्ति। कथं योग्यता नास्ति? द्वयोः कारकयोर्मध्ये अन्वय योग्यता नास्ति। कारकस्य क्रियायामेव अन्वय योग्यता वर्तते। क्रियायाः कारके एव अन्वय योग्यता वर्तते। तदेव उच्यते योग्यता विधात् अन्वय प्रयोजक रूपवत्वस्य तथात्वात्। तथात्वात् अर्थात् योग्यतात्वात्। अर्थात किं नाम योग्यतात्वं? तदानीम् उच्यते योग्यतात्वं च अन्वय प्रयोजक रूपवत्वं योग्यतात्वम्। अन्वय प्रयोजक रूपवत्वं यत्र अन्वय प्रयोजक रूपं स्यात् तत्रैव योग्यता भवति अन्वयस्य। यथा एकम् उदाहरणं दीयते। घटेन जलम् आहर। तर्हि घटेन जलम् आहर इत्यत्र घटान्वय योग्यता जलाहरणे। घटस्य जलाहरणे अन्वयो भवति। तर्हि घटपदेन घटत्वावच्छिन्नः प्रकृत्यर्थतावच्छेदकावच्छिन्नः क्रियते। घटत्वावच्छिन्नः क्रियते। तर्हि घटत्वावच्छिन्नस्य सत्वादेव अन्वयोग्यता आगच्छति किम्? घटत्वावच्छिन्नत्वस्य सत्वमात्रेण न अन्वयोग्यता आगच्छति। यथा घटेन जलम् आहर इत्यत्र जलाहरणे कस्य घटस्य अन्वयः? यस्मिन् घटे छिद्रः नास्ति। यदि छिद्रः अस्ति तर्हि जलाहरणं भवितुं न शक्यते। जलं निःसृतं स्यात् इति मन्ये। तर्हि जलं निःसृतं स्यात्। तर्हि घटत्वावच्छिन्न प्रकृत्यर्थावच्छेदकावच्छिन्नः तत्रापि अस्ति। किन्तु
केवल प्रकृत्यर्थावच्छेदकावच्छिन्न मात्रेण अन्वयोग्यता भविष्यति इति नास्ति। तत्र अन्वयोग्यता न अन्वय प्रयोजक रूपवत्वम अपेक्षितम अस्ति। अन्वय रूपम घटे छिद्रारहित घटस्य रूपम अस्ति तदपेक्षितं वर्तते। यत्र छिद्रं नास्ति तादृशं रूपम अपेक्षते घटे, तादृशे घटे एव जलाहरण योग्यता वर्तते। तेनैव प्रकारेण उच्यते कि अन्वय प्रयोजक रूपवत्वस्य परस्परान्वय प्रयोजक रूपवत्वं नास्ति। कर्तिकर्मकारकयोर्मध्ये परस्परान्वय प्रयोजक रूपवत्वं नास्ति। तस्मात् कारणात् तयोर्मध्ये योग्यतायाः अभावात् जेन प्रकारेण बहन्या सिञ्चति इति उदाहरणं प्रसिद्धमस्ति। अत्र रूप इत्यनेन किं गृह्यते? अत्र रूपपदस्य को अर्थः? रूपपदस्य अर्थः तदुच्यते यथा घटः अस्ति न, घटस्य रूपं किमस्ति? घटे छिद्ररहितं यद् रूपमस्ति घटस्य छिद्ररहितं यद् रूपमस्ति तादृशे घटे छिद्ररहितं रूपमस्ति। तदानीमेव रूपवत्वं परस्परान्वय प्रयोजक रूपवत्वं घटे भविष्यति। यदि छिद्रः वर्तते तर्हि तथा भवितुं न शक्यते। परस्परान्वय रूपवत्वं तस्मिन् घटे भवितुं न शक्यते। छिद्रे सति अन्वयः न भवति इति कथं? सति छिद्रे अन्वयो न भवति इति कथं? तदेव उच्यते कि जलाहरणं घटेन जलम् आहर इति केनचित् उच्चारितम्। अर्थक्रियाकारित्वम् इति उच्यतां तर्हि रूपं नाम। आमाम् अर्थक्रियाकारित्वं तदेव अन्वय। अर्थक्रियाकारित्वमेव अन्वयः। अर्थक्रियाकारित्वमेव अन्वयः अत्र उच्यते। तदेव सत्यं। अत्र तु मन्ये प्रकृतस्थले गुणानां च सम्बन्धः समत्वात् इति कृत्वा तत्र पाकं कृतवान् इत्यादि स्थले तत् मीमांसक मते परस्परम् अन्वयः न स्यात्। यतोहि नामार्थयोः एव अन्वयः तर्हि उभयस्यापि नामार्थत्वात् तत्र क्रियायाम् अन्वयः न स्यात्। अतएव तावत् परस्पर अन्वय योग्यता नास्ति इति मन्ये। आमां तदेव उच्यते। तर्हि तदेव उच्यते कि अन्वय प्रयोजक रूपवत्व तथात्वात् अर्थात् योग्यतात्वात् क्रियात्वमेव तदेव उच्यते। अग्रे क्रियात्वमेव हि कारकान्वयितावच्छेदकम् इति वक्ष्यते। सुबर्थ प्रकरणे क्रियात्वं किमस्ति? क्रियात्वमेव कारकान्वयितावच्छेदकम् उच्यते। कारकं तथा कारकान्वयी क्रिया कारकान्वयिता क्रियायां कारकान्वयितावच्छेदकं क्रियात्वं तदेव उच्यते। कारकान्वयितावच्छेदकं क्रियात्वं तर्हि कारकान्वयितावच्छेदकं पक्वान् इत्यत्र नास्ति। तदेव ददामिश्रमहोदयैः प्रतिपादितं कारकान्वयितावच्छेदकम् अत्र नास्ति। अतः कारकान्वयितावच्छेदक रूपत्वस्य अभावात् तत्र परस्परतयोर्मध्ये सम्बन्धसामान्येनापि अन्वयः कर्तुं न शक्यते इति भावः प्रतिपाद्यते। सोमेन यजेत् इत्यत्र अस्तु नाम, परञ्च अत्र न भविष्यति इति। अत्र न भवितुं न शक्यते। महान् सन्तोषः च। अत्रैव समापनीय, यतोहि समयोपि जातः। अत्यन्तं किञ्चित् अवशिष्यते तदेतद् आविष्कर्तुं विवरणेन धात्वर्थ अक्तवतु अर्थयोः कर्मत्वकर्तृत्वे दर्शयति कृतवान् पाकमिति। अर्थात् एतत् सर्वम् आविष्कर्तुमेव विवरणेन अर्थात् पक्वान् इत्यस्य विवरणेन पाकं कृतवान् इति दर्शयति। पक्वान् इत्यस्य विवरणं किमस्ति? पाकं कृतवान्। तदेव विवरणं दर्शयति पाकं कृतवान्। अर्थात् पाकं कृतवान् इत्यत्र कर्मकर्तृकारकयोर्मध्ये अन्वयः न सम्भवति इति। एतदेव आविष्कर्तुमेव तस्मात् करोति धातुः स्यात् व्याख्यानं न त्वसौतिनां पक्वान् कृतवान् पाकं पक्वान् इत्यस्य विवरणं पाकं कृतवान् इति उक्तम्। वस्तुतस्तु इत्यतः
स्व भवेत् हाँ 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 सत्यम सत्यम हाँ हाँ सत्यम स्व स्व प्रवृत्ति भवेत् भवतु नाम शनै शनै भवेत् इति वरम् और मन्ये सर्वेपि अत्यन्तं प्रसन्नाः अत्यन्तं कठिनोऽपि अयं विषयः तथापि भवता सारल्येन समाहितं सर्वम् एतत् सर्वेपि वस्तुतः कश्चन प्रश्नः प्रश्नः अस्ति आम् वदेत् कस्यचित् छात्रस्य प्रश्नश्चेत् वक्तव्यं जिज्ञासा च अस्ति वदेत् अश्विनेः वर्तते वा अश्विनी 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 वदेत् अश्विनी गुरुजी अश्विनी सर्वं सर्वोऽपि संशयः अपगतः भवतां व्याख्यानेन। वस्तुतः सर्वजन ग्राह्यः अत्यन्तं कठिनोऽपि विषयः सर्वजन ग्राह्यः इदानीं जातः। इदानीं राजधर्ममिश्र महोदयान् प्रणम्य अग्रजान् जेषां कृपया सर्वः कार्यक्रमः चलति उमेश नेपाल महोदयान् प्रणम्य ते अस्माकं मित्रमणयः सन्ति। यदि गुरुवः सन्ति अशोक तिवारी महोदयाः तान् अपि प्रणम्य न सन्ति तथापि तान् प्रणम्य इदानीम् अत्रैव विरमामि। गणेश्वर झा महोदयाः अपि सन्ति। महोदयाः सन्ति नमो नमः गणेश्वर झा महोदयाः नमो नमः। अरे भवन्तः विद्वांसः सन्ति भवतां व्याख्यानेन एवं प्रतीयते पांडे एवं प्रतीयते अत्र गणेश्वर झा महोदयाः उमेश नेपाल महोदयाः एवं च विष्णुकांत पांडे महोदयाः इति हेतुस्तदुद्भवेः। अस्य सर्वमपि हेतुत्वं तत्रैव त्रिष्वपि एव तिष्ठति। एते सर्वे सन्ति अत्र अत्रैव व्याख्यान नहीं वस्तुतः नेपाल जी अब इनको आप बधाई दीजिए और कहिए इसी तरह से हमें 1-2 दिन लगातार 2-3 दिन तक जितना भी दे सके, क्योंकि बहुत आनंद आ रहा है पांडे जी विष्णुकांत जी और इन्हीं के द्वारा यह प्रकल्प तैयार किया गया था। सबसे पहले हम दोनों ने ही आपस में बात की थी, मैं और विष्णुकांत जी। हाँ ध्वनि श्रूयते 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 नमो नमः नमामि। तो मुझे क्या बधाई, बहुत बहुत बधाई और इसी तरह से यह प्रकल्प चलता रहे और 3-4 दिनों तक आप ही को संभालना है। तो राजधर जी ने जैसा कहा मैंने कह दिया। और दूसरी बात वास्तव में मैं अपनी ओर से कहता हूँ, अब जो आज की हमारे व्याख्याता रहे अद्य तनस्य व्याख्यानस्य प्रवचनकर्ता रहा विष्णुकांत पांडे महोदयाः आचार्याः, तेषां कृते अनेकशः धन्यवादान् व्याहरामि। और विशिष्य अस्मिन् कार्यक्रमे समुत्थाय सर्वान् अस्मान् अनुगृहीतवद्भ्यः गणेश्वर झा महोदयेभ्यः अपि अनेकशः धन्यवादान् व्याहरामि। और सबसे अधिक धन्यवाद तो इनको देना है जो बच्चे रेगुलर यहाँ उपस्थित रह रहे हैं। सबसे बड़ी बात ये है यहाँ पर राकेश सोद, प्रिया कुलकर्णी, मृत्युंजय मिश्र, पद्मा श्रीराम, गोविंद पौडेल, देव अश्विनी ठाकुर, आचार्य अनंत, कृष्णदेव इत्यादि, संस्कृतम ब्रह्मांडम इत्यादि अनेक उसका नाम संस्कृतम ब्रह्मांडम है। जितने भी छात्र हैं आप सभी छात्रों को बहुत बहुत बधाई। इसी तरह से शास्त्रों को जानने की अपनी उत्सुकता जिज्ञासा बनाए रखिए, शास्त्रों को जानिए, आगे भी प्रसार कीजिए। हम लोगों को बहुत इससे उत्साह मिलता है। और इस कार्यक्रम के संयोजक राजधर जी को तो धन्यवाद हम देते ही हैं। कहते हुए इस कार्यक्रम का मैं अभी यही समापन करना चाहता हूँ। धन्यवाद धन्यवाद। हम फिर अपन कल मिलते हैं। अच्छा, नमो नमः। बहुत बहुत धन्यवाद, आभार सबको, प्रणाम प्रणाम, नमो नमः। धन्यवाद गुरुजी। धन्यवाद धन्यवाद। प्रणाम गुरुजी। प्रणाम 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 प्रणाम।